गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओं नमः सर्वभूतानि इष्टभ्य परितिष्ठते अखण्डानन्दबोधाय पूर्णाय परमात्मने। सीतारामगुरुकुलपक्षतः शास्त्रस्त्रीः इति नाम्ना शास्त्रवाक्यार्थसभा प्रायः वर्षद्वयात् अत्र अस्माभिः अनुष्ठीयते। मध्ये कदाचित् विच्छिन्ना वर्तते, पुनः तथापि अभिवर्धिता वर्तते इयं सभा। अद्य इमां सभाम् अलङ्कर्तुम् अत्र अतिथिरूपेण विशिष्टातिथिरूपेण उपस्थिताः सन्ति आचार्याः श्रीमन्तः मधुसूदन आचार्याः। तान् अहम् आदौ प्रणिपत्य अन्यान् च विदुषः अत्र सानन्दम् अहम् अत्र आह्वयामि। तत्र अद्य प्रथमतः वाक्यार्थं प्रस्तौति ब्रह्मश्री श्रीमन्तः अय्यारप्प गणपाठिनः। ते प्रथमं वाक्यार्थं करिष्यन्ति। तदनु श्रीकृष्णगणपाठिनः, तदनु लक्ष्मीनारायणशास्त्रिणः, ततः परं सुरेशकृष्णशास्त्रिणः, अनन्तरं श्रीवत्सः इति एवम् अत्र अद्य पञ्चवाक्यार्थाः इति अस्माभिः निश्चिताः। तत्र यथा सन्दर्भम् अत्र अद्य वाक्यार्थः अत्र अनुष्ठीयते। तत्र आदौ एतान् अहं प्रार्थयामि अय्यारप्पगणपाठिनः ते आदौ वाक्यार्थं कुर्वन्तु इति। किञ्चित् मुखं सम्यक् प्रदर्श्य। तत्र तर्कसङ्ग्रहदीपिका प्रकाशिकानुसारेण अन्यथाख्यातिनिरूपणविषये किञ्चिदुच्यते। तत्र दीपिकायां पङ्क्तिः ननु सर्वेषां ज्ञानानां यथार्थत्वात् अयथार्थज्ञानमेव नास्ति इति। तत्र प्राभाकराः पूर्वपक्षिणः नाम तत्र ते सर्वाण्यपि ज्ञानानि तद्वति तत्प्रकारकत्वरूपप्रमात्ववन्ति इति तेषाम् आशयः। किमपि ज्ञानं तदभाववति तत्प्रकारकत्वरूप अप्रमात्ववत् न इति। तत्र अयं तत्र तस्य मतस्य अनुवादः कृतः सर्वेषामपि ज्ञानानां यथार्थत्वात् अयथार्थज्ञानमेव नास्ति इति। तादृशः अनुवादः न युक्तः इति शङ्का जायते। यतोहि अयथार्थज्ञानमेव नास्ति इत्यत्र अयथार्थज्ञानं प्रसिद्धं वा न वा इति विकल्पः क्रियते। प्रसिद्धं चेत् तस्य निषेधः न युक्तः, अप्रसिद्धं चेत् प्रतियोग्यप्रसिद्ध्या अभावस्यापि अप्रसिद्धिः। अतः तस्य निषेधः अप्रसिद्धावपि अयुक्तः इति। तत्र प्रकाशिकायाम् उच्यते तदभाववद्विशेष्यकत्वावच्छिन्न तत्प्रकारकत्वरूप अयथार्थत्ववत् न ज्ञानम् इति इत्यर्थः इति। नाम तत्र अयथार्थत्ववत् न भवति ज्ञानत्वावच्छिन्नम् इत्यर्थः। तथा सति अयथार्थत्वं प्रसिद्धं वा इति शङ्का जायते। अयथार्थत्वम् इच्छादौ प्रसिद्धम् इत्यतः तत्र समाधानम् इति तत्र समाधानम्। इच्छादौ प्रसिद्धिर्वर्तते अयथार्थत्वस्य। तत्र
अयं क्रमः जानाति इच्छति यतते इति तत्र प्रवृत्तिं प्रति ज्ञानं कारणम्। एकं क्षणं हा, कृपया सम्यक् मुखं भवतामेव वाक्यार्थः अस्ति अतः सम्यक् मुखं प्रदर्श्य वाक्यार्थः उपस्थाप्यतां। ये समागताः विद्वांसः कृपया सम्प्रार्थ्यन्ते सर्वेपि मुखं प्रयच्छन्तु, मुखं प्रदर्शयन्तु। एकवारं तथा सति निर्वाहकानां सौलभ्यं भविष्यति। समीचीनम्, अग्रे अनुवर्तताम्। तत्र जानाति इच्छति यतते इति क्रमः। प्रथमं कस्यचित् पुरुषस्य जलज्ञानं जायते, ततः परं तस्य जले सः जलेच्छुः चेत् तस्य जले प्रवृत्तिर्भवति। सा च प्रवृत्तिः कदाचित् सफला भवति, कदाचित् विफला भवति। तत्र प्रवृत्तौ वैलक्षण्यं किं प्रयुक्तम् इति चेत् तद्धेतुभूतज्ञानप्रयुक्तम् इति वक्तव्यं। तथा सति ज्ञानस्य द्वैविध्यं वक्तव्यमेव, किन्तु सर्वस्यापि ज्ञानस्य यथार्थत्वे तत् न भवति इति शङ्का जायते। तत्र वैलक्षण्यम् अङ्गीक्रियते चेत् किञ्चित् ज्ञानं प्रमात्मकं, किञ्चित् ज्ञानं भ्रमात्मकम् इति उक्तं चेत् भ्रमात्मकज्ञानजन्या प्रवृत्तिः विफला, प्रमात्मकज्ञानजन्या प्रवृत्तिः सफला इति समाधातुं शक्यते। किन्तु यदि वैलक्षण्यं नाङ्गीक्रियते तथा वक्तुं न शक्यते। अतः इति शङ्का जायते। तत्र समाधानम् उच्यते प्राभाकरैः। क्लृप्तनियतपूर्ववर्तिभ्यां पुरोवर्तिविशेष्यक किम् इदानीं यत्र पुरोवर्तिविशेष्यक तत्प्रकारक नाम इदानीं यदि रजतम् इति ज्ञानं जायते, सुक्तौ जायते चेत् तज्जन्यप्रवृत्तिः विफला, रजते एव जायते चेत् सफला इति वक्तव्यं। तत्र तस्मिन् स्थले पुरोवर्तिविशेष्यक रजतस्मरणाभ्यामेव क्लृप्तनियतपूर्ववर्तिभ्यां पुरोवर्तिविशेष्यक ज्ञान रजतस्मरणाभ्य नाम ज्ञानं नाम ग्रहणम् अनुभवः इत्यर्थः। पुरोवर्तिग्रहण रजतस्मरणाभ्यामेव प्रवृत्तिः सम्भवति। अतः विशिष्टज्ञानस्य कल्पनं न, तस्य तात्पर्यम् एवं कल्पनं मास्तु इति तेषाम् आशयः। तस्य तात्पर्यं यदि नैयायिकैरपि भ्रमात्मकज्ञानात् पूर्वं रजतस्मरणम् अङ्गीक्रियते, यतोहि रजतत्वस्य भानं, विशिष्टज्ञाने रजतत्वस्य भानं ज्ञानलक्षणप्रत्यासत्या एव, न तु इन्द्रियसन्निकर्षेण। तत्र विषयस्य अभावात् इन्द्रियसन्निकर्षः न भवति, यतः ज्ञानलक्षणप्रत्यासत्या भासते इति उच्यते नैयायिकैः। तत्र ज्ञानं च स्मरणात्मकम् आपणस्थरजतादिस्मरणात्मकम् इत्युच्यते। अतः रजतस्मरणं तु स्मरणस्य अन्वयव्यतिरेकौ क्लृप्तौ, अतः एवम् इदम् इति ज्ञानमपि पुरोवर्तिज्ञानमपि अङ्गीक्रियते नैयायिकैः। अतः क्लृप्तनियतपूर्ववर्ती भवति तौ, क्लृप्तनियतपूर्ववर्तिनौ भवतः तौ। अतः ताभ्यामेव प्रवृत्तिः सम्भवति चेत्, इत्युक्ते तद्धेतोरेवास्य तद्धेतुत्वे मध्ये किन्तेन इति न्यायात् अत्र विशिष्टज्ञानेन किं प्रयोजनम् इति शङ्का। अतः पुरोवर्तिविशेषकज्ञान रजतस्मृतिभ्यामेव प्रवृत्तिः सम्भवति। अतः विशिष्टज्ञानस्य कल्पनं अयुक्तम् इति तैः उच्यते प्राभाकरैः। तत्र पुनः नैयायिकैः उच्यते यदि एवं पुरोवर्तिविशेषक इदम् इति ज्ञानम् एवं रजतस्मरणं च प्रवृत्तिं प्रति कारणम् इत्युच्यते, तर्हि यदि न इदं रजतम् इति ज्ञानं जायते तत्रापि प्रवृत्त्यापत्तिः, किन्तु तत्र प्रवृत्तिः न अनुभवसिद्धा, प्रवृत्तिः न जायते।
यत्र न इदं रजतम् इति ज्ञानं जातं तत्र प्रवृत्तिः न भवति किन्तु प्रवृत्त्यापत्तिः तत्र रजतस्मरण पुरोवर्तिज्ञानाभ्यां सत्त्वात् कारणसत्त्वात् कार्यापत्तिः इति शङ्का नैयायिकैः क्रियते तत्र पुनः प्राभाकरैः उच्यते इष्टभेदाग्रहः कारणं ज्ञानं प्रति प्रवृत्तित्वावच्छिन्नं प्रति इष्टभेदाग्रहः कारणम् इत्युच्यते तथा सति अत्र तु यदि शुक्तौ इदं रजतम् इति ज्ञानं जायते तत्र इष्टं रजतं तद्भेदः न गृहीतः शुक्तौ अतः इष्टभेदाग्रहः इष्टभेदग्रहाभावः वर्तते इति कारणं वर्तते इति तत्र प्रवृत्तिर्जायते नेदं रजतम् इत्यत्र तु भेदः गृह्यते न इत्यनेन भेदः गृह्यते इत्यतः तत्र भेदाग्रह इष्टं रजतम् इष्टभेदः गृह्यते तत्र अतः इष्टभेदग्रहः एव वर्तते न तु इष्टभेदग्रहाभावः इत्यतः तत्र कारणाभावात् न प्रवृत्तिः इति तैः समाधीयते इति तेषाम् आशयः तत्र नैयायिकैः उच्यते प्राभाकरैः अपि प्रमात्मकज्ञानस्थले इदं रजतं रजते इदं रजतम् इति ज्ञानं यत्र जायते तत्र भोः वीडियो किञ्चित् सम्यक् एवं वदतु इदं रजतम् इति ज्ञानं रजते इदं रजतम् इति ज्ञानं यदा जायते तर्हि प्राभाकरैः अपि विशिष्टज्ञानस्य प्रवृत्तिं प्रति कारणत्वं संवादिप्रवृत्तिं प्रति विशिष्टज्ञानस्य कारणत्वं प्राभाकरैः अपि अङ्गीक्रियते यतोहि तदनङ्गीकारे रजतस्मृति रजतस्मृतेः एवं पुरोवर्तिज्ञानस्य इष्टभेदाग्रहस्य इत्येतत्त्रयस्य कारणतापत्तिः इति गौरवं स्यात् अतः तैरपि किमर्थं तैः अङ्गीकृतमेव खलु तैः प्राभाकरैः अङ्गीकृतमेव तत्तु विसंवादिप्रवृत्तिस्थले अस्तु प्रवृत्तिसामान्यं प्रत्येव इष्टभेद अग्रहः पुरोवर्तिज्ञानम् अनन्तरं रजतस्मृतिः एतत्त्रयाणां प्रवृत्तिसामान्यं प्रत्येव कारणत्वं स्वीक्रियतां लाघवात् अस्तु भवतु प्रश्नः अवगतः प्रश्नः अवगतः अनुद्यतः तदेव तस्य इष्टभेदाग्रहस्य रजतस्मृतेः एवं अनुभवस्य च किम् इदं पुरोवर्तिज्ञानस्यापि पुरोवर्तिविशेषकज्ञानस्यापि प्रवृत्तिसामान्यं प्रत्येव कारणत्वम् अङ्गीक्रियतां कुतः विसंवादिप्रवृत्तिमात्रं प्रति इति प्रश्नः रजतस्मरणं भवति वा तत्र अपेक्षितमेव रजतस्मरणमिति नास्ति विशेषणज्ञानविधया किञ्चित् ज्ञानम् अपेक्षितम् नैयायिकमतापेक्षया कस्मिन् अंशे गौरवम् नैयायिकेन पृच्छ्यते किमिति संवादिप्रवृत्तिं प्रति कारणत्रये कल्पनापत्या गौरवम् इत्युच्यते नैयायिकेन एवं नैयायिकमतापेक्षया गौरवं कथम् नैयायिकस्य विशिष्टज्ञानम् उक्तं संवादिप्रवृत्तिं प्रति विशिष्टज्ञानं
नैयायिकेन इदानीं तत्र संवादिप्रवृत्तिं प्रति विशिष्टज्ञानस्य कारणत्वम् इति एकं प्राभाकरेण स्वीकर्तव्यं। विसंवादिप्रवृत्तिं प्रति एतेषां त्रयाणां कारणत्वं स्वीकर्तव्यं। तदपेक्षया प्रवृत्तिसामान्यं प्रति विशिष्टज्ञानस्य कारणत्वं स्वीक्रियते चेत् लाघवमस्ति इति नैयायिकाः पृच्छति प्राभाकरं प्रति। इदानीं नैयायिकेन किमर्थम् एवं पृच्छ्यते तथा नैव प्रष्टव्यं। यतः अत्रापि अस्माभिः प्रवृत्तिसामान्यं प्रति एतेषां त्रयाणामेव कारणत्वं स्वीक्रियते, विशिष्टज्ञानस्यैव कारणत्वं मास्तु इति प्राभाकरेण वक्तुं शक्यते वा इति। तथापि गौरवं तदैव अस्ति। तत्र विशिष्टज्ञानं सम्भवति। प्राभाकरमते सत्यरजतस्थले विशिष्टज्ञानं सम्भवति। प्रवृत्तिकारणतायां गौरवं स्यात्। त्रयाणां कारणत्व अङ्गीकारे प्रवृत्तिकारणतायां विशिष्टज्ञानं प्रति तत्सर्वं कारणं भवतु। धर्मज्ञानम् इत्यादिकं तत्रापि धर्मेन्द्रियसन्निकर्षः एव अपेक्षितः नैयायिकमते। धर्मज्ञानं धर्मेन्द्रियसन्निकर्षः इति द्वयमेव अपेक्षितं। परन्तु प्रवृत्तिं प्रति किं कारणम् इति पृष्टे विशिष्टज्ञानत्वेन एका कारणता अङ्गीक्रियते चेत् लाघवं भवति। कारणता सम्भवत्यपि प्राभाकरमते। इदानीं नैयायिकमतेपि बाधज्ञानं न भवेत्। न सत्यरजतस्थले विशिष्टज्ञानं सम्भवति। कुतः? सन्निकर्षसम्भवात्, लौकिकसन्निकर्षसम्भवात्। ज्ञानलक्षणसन्निकर्षकल्पनाप्रयुक्तगौरवस्य अप्रसक्तेः तत्र सन्निकर्षः संयुक्तसमवायाख्यः सन्निकर्षः सम्भवति। अतः विशिष्टज्ञानं तैः अङ्गीक्रियते। नैयायिकैः विसंवादिप्रवृत्तिजनकं ज्ञानं ज्ञानलक्षणसन्निकर्षेणैव उपपादनीयं भवति। तच्च अयुक्तम् इति तेषाम् आशयः। लौकिकसन्निकर्षः न सम्भवति तत्र। चक्षुः संयुक्ता शुक्तिरेव किल विसंवादिप्रवृत्तिस्थले। तत्समवायः न रजतत्वे। तत्र विशिष्टज्ञानं न सम्भवति सन्निकर्ष अनङ्गीकारे इति। अतः प्राभाकरैरपि तत्र विशिष्टज्ञानं संवादिप्रवृत्तिं प्रति कारणम् इत्यङ्गीक्रियते। तत्र विशिष्टज्ञानत्वावच्छिन्नं प्रवृत्तित्वावच्छिन्नं प्रत्येव कारणं भवतु कार्यतावच्छेदकलाघवात्। अतः तत्र कारणत्वं कल्प्यते। नाम इयं प्रवृत्तिः पुरोवर्तिविशेष्यक इष्टतावच्छेदकप्रकारकज्ञानजन्या प्रवृत्तित्वात् रजतस्थलीयप्रवृत्तिवत् इत्यनुमानम् अत्र विवक्षितम्। तेन अनुमीयते तथा तेन कल्प्यते पुनः उच्यताम् अनुमानम्। इयं प्रवृत्तिः पुरोवर्तिविशेष्यक इष्टतावच्छेदकप्रकारकज्ञानजन्या प्रवृत्तित्वात् रजतस्थलीयप्रवृत्तिवत् इति इत्यनुमानम्। तथा सति तत्र विशिष्टज्ञानस्यैव कारणत्वं लाघवात् इति अतः अन्यथाख्यातिः कथं सिद्ध्यति? तथा सति विशिष्टज्ञानम् एव अन्यथाख्यातिः इत्युच्यते। नाम न अनेन अनुमानेन कीदृशं ज्ञानं सिद्ध्यति? रजतत्वाभाववद्विशेष्यक रजतत्वप्रकारकज्ञानं सिद्ध्यति। कथं?
तत्र इष्टतावच्छ इयं प्रवृत्तिः इष्टतावच्छेदकप्रकारकज्ञानजन्य नाम पुरोवृत्तिविशेष्यक इष्टतावच्छेदकप्रकारकज्ञानजन्या नाम इदं रजतम् इति ज्ञाने पुरोवर्ती शुक्तिः भवति पुरोवर्तिः शुक्तिः भवति प्रवृत्तिनी शुक्तिः पुरोवर्तिनी शुक्तिः रजतत्वम् इष्टतावच्छेदकम् इति इदं रजतम् इति ज्ञानम् इष्टता पुरोवर्तिविशेष्यक इष्टतावच्छेदकप्रकारकज्ञानम् तज्जन्या इति सिद्धम् अस्याः प्रवृत्तेः तज्जन्यत्वं सिद्धं तथा च साध्यतावच्छेदकस्यापि साध्यत्वं तस्य असिद्धत्वे भवति इति तद्भवतु पुरोवर्तिनी शुक्तिः इष्टतावच्छेदकञ्च रजतत्वं शुक्तिविशेषकं रजतत्वप्रकारकज्ञानं रजतत्वाभाववद्विशेष्यकं विशेष्यकत्वावच्छिन्न रजतत्वप्रकारकत्ववत् अतः तत्सिद्ध्यति अस्तु भवता आदौ अयथार्थज्ञानं नास्ति इति उक्तं खलु तथा प्राभाकरमते वक्तुं शक्यते वा तदेव सिद्ध्यसिद्धिभ्यां व्याघातः इति चेत् तत्र तदपि उक्तम् इति मन्ये तत्र अयथार्थज्ञानं नास्ति इत्युक्ते अयथार्थज्ञानं प्रसिद्धं चेत् निषेधः विप्रतिपत्तिस्वरूपं किं भविष्यति भवता सिद्ध्यसिद्धिभ्यां व्याघातः इति उक्तं खलु कः अर्थः तस्य प्रसिद्ध्या अप्रसिद्ध्या च किं तात्पर्यं तस्य खण्डनं वा किं वक्तव्यं नाम अयथार्थज्ञानं नास्ति इति वक्तुं न शक्यते इति तात्पर्यं नाम न श्रूयते चिन्ता अस्तु भवतु समीचीनं भवतु तत् परम् अग्रिमवाक्यार्थः श्रीकृष्णमहोदयानां भविष्यति तान् अहं सम्प्रार्थये अत्र आगत्य वाक्यार्थम् उपस्थापयन्तु इति नमस्कारः श्रीगुरुभ्यो नमः आदौ कञ्चन विषयम् उक्त्वा अग्रे वाक्यार्थस्य आरम्भः क्रियते नाम आरम्भे वर्षद्वयात् प्राक् इयं सभा आरब्धा इत्युक्तं किन्तु आन्लैन् माध्यमेन श्रूयते खलु श्रूयते आन्लैन् माध्यमेन वर्षद्वयात् प्राक् आरब्धा इयं सभा ततः प्राक् पितृचरणानां काले एव प्रायेण 8 वर्षेभ्यः प्रागेव इयं सभा शास्त्रश्रीः इति नाम्ना इयं सभा आरब्धा एवं चलति च इति तदेव निवेदयितुम् इच्छामि श्रीगुरुभ्यो नमः तत्र शारीरकमीमांसायां प्रथमं सूत्रमस्ति अथातो ब्रह्मजिज्ञासा इति तत्र एतत् सूत्रघटकीभूत ब्रह्मजिज्ञासा शब्दस्य विग्रहः भाष्यकारैः प्रदर्शितः ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा इति अत्र ब्रह्मणः जिज्ञासा इति विग्रहः किमर्थं प्रदर्शितः विग्रहप्रदर्शनस्य कृत्यं किम् इति चिन्त्यते विषयः अधिकः नास्ति अल्पः एव अस्ति तथापि प्रतिपाद्यते नाम ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा इति भाष्यपङ्क्तिरस्ति अत्र ब्रह्मजिज्ञासा शब्दस्य ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा इति षष्ठी तत्पुरुषः इति तु सुगमं भवति तत्र ब्रह्मणः जिज्ञासा इति विग्रहः सुगमः भवति तद् भाष्ये प्रदर्शनीयम् इति नास्ति किमर्थं भाष्यकारैः विशिष्य विग्रहः प्रदर्श्यते इति पृच्छायां तत्र वृत्तिकृतां मतम् एवमस्ति ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति
चतुर्थी तत्पुरुषः वृत्तिकृद्भिः समाश्रितः तन्मत निराकरणार्थं ब्रह्मणः जिज्ञासा इति षष्ठी तत्पुरुषः एव अत्र समाश्रयणीयः इति वक्तुम् एवं विग्रहः प्रदर्शितः भाष्यकारैः इति। तत्र वृत्तिकाराः उपवर्षाचार्याः इति श्रूयते। तैः कुतः अत्र चतुर्थी तत्पुरुषः समाश्रितः इति शङ्कायां तत्र एवं प्रतिपाद्यते। नाम व्याकरण वार्तिककार कात्यायनमतानुरोधेन अत्र चतुर्थी तत्पुरुषः समाश्रितः उपवर्षाचार्यैः इति। तत्कथम् इति चेत् चतुर्थी तदर्थार्थ बलिहित सुख रक्षितैः इति पाणिनीयं स्मरणं। तस्य अयमर्थः चतुर्थ्यन्तः तदर्थवचनादिभिः शब्दैः समस्यते इति। नाम चतुर्थ्यन्तः शब्दः तदर्थवाचक शब्देन समस्यते। एवं अर्थ बलि हित सुख रक्षित शब्दैश्च समस्यते इति। नाम अत्र चतुर्थी तत्पुरुषः भवति इति। उदाहरणार्थं कुण्डलाय हिरण्यं कुण्डलहिरण्यम् इति। तत्र चतुर्थी तदर्थ इत्यत्र तदर्थ शब्द घटकीभूत तच्छब्दः चतुर्थ्यन्त शब्दार्थं परामर्शति। शब्दार्थं चतुर्थ्यन्त शब्दार्थः तच्छब्देन परामर्श्यते। तस्मै इदं तदर्थम् इति। तथा च कुण्डलाय इति चतुर्थ्यन्त शब्दार्थः भवति कुण्डलं। तच्छेषः भवति हिरण्यशब्दार्थः हिरण्यम्। अतः तच्छेष नाम चतुर्थ्यन्त शब्दार्थ कुण्डल शेष हिरण्य वाचकः भवति हिरण्यशब्दः। अतः चतुर्थ्यन्त शब्दः तदर्थवाचक हिरण्यशब्देन चतुर्थ्यन्त कुण्डल शब्दः तदर्थवाचक हिरण्यशब्देन समस्यते इति। एवं प्रथमः अर्थः। ततः परम् अर्थादिशब्दैश्च समस्यते पुरुषार्थम् इति। एवं अर्थ बलि कुबेराय बलिः कुबेरबलिः अश्वाय रक्षितम् अश्वरक्षितम् एवं रीत्या अत्र चतुर्थी तत्पुरुषः भवति इति सूत्रस्य अर्थः। अत्र वार्तिककारैः एकः प्रश्नः क्रियते। यदि एवमुच्येत नाम चतुर्थ्यन्त शब्दः तदर्थवाचक शब्दाविशेषेण समस्यते इति यदि स्वीक्रियेत तर्हि अतिप्रसक्तिः स्यात् इति। नाम अवहननाय उलूखलम् इति स्यात्। अवहननोलूखलम् अवहननाय उलूखलम् इति स्यात् इति। तत्र चतुर्थी तत्पुरुषः नेष्यते किन्तु तत्रापि स्यात् चतुर्थी तत्पुरुषः इति। कुतः इत्युक्तौ चतुर्थ्यन्तः शब्दः भवति अवहनन शब्दः। उलूखल शब्दः चतुर्थ्यन्त अवहनन शब्दार्थ अवहनन शेषवाचकः वर्तते। नाम अवहननार्थं खलु उलूखलम्। अतः तत्रापि अवहननाय उलूखलम् इति चतुर्थी तत्पुरुषः स्यात् किन्तु तन्नेष्यते। अतः सूत्रस्य यथाश्रुतार्थः स्वीकर्तुं न शक्यते खलु इति एकं वार्तिकं तैः कृतमस्ति कात्यायनाचार्यैः। चतुर्थी तदर्थमात्रेणेति चेत् सर्वप्रसङ्गः अविशेषात् इति। यदि तथा स्यात् तर्हि अन्यत्रापि प्रसङ्गः स्यात् अविशेषेण प्रसङ्गः स्यात् इति। अतः कश्चन नियमः वार्तिककारैः कृतः विकृतिः प्रकृत्या इति। नाम चतुर्थ्यन्तशब्दः एवं तदर्थवाचकशब्दश्च यदि प्रकृतिविकृतिभावापन्नयोः अर्थयोः वाचकौ भवेताम् तर्हि तयोः चतुर्थ्यन्तशब्द तदर्थ
वाचकशब्दयोः चतुर्थी तत्पुरुषः भवति इति कश्चन नियमः क्रियते इति नियमार्थं वार्तिकं प्रणीतं तैः। श्रूयते खलु? राम राम। श्रूयते श्रूयते श्रूयते। एवं नाम इदानीं चतुर्थ्यन्तशब्दार्थः तदर्थवाचकशब्दार्थस्य विकृतिर्भवेत्। तदर्थवाचकशब्दार्थः प्रकृतिर्भवेत्। यथा कुण्डलाय हिरण्यम् इत्यत्र कुण्डलाय इति चतुर्थ्यन्तः शब्दः, चतुर्थ्यन्तशब्दार्थः कुण्डलं, तच्च कुण्डलं तदर्थवाचक हिरण्यशब्दार्थस्य हिरण्यस्य विकृतिर्भवति। अतः कुण्डल एवं हिरण्यरूपपदार्थयोः प्रकृतिविकृतिभावः वर्तते इत्यतः प्रकृतिविकृतिभावापन्नयोः अर्थयोः वाचकत्वात् अनयोः चतुर्थ्यन्त कुण्डलशब्द एवं तदर्थवाचक हिरण्यशब्दयोः चतुर्थी तत्पुरुषः भवति इति एवं नियमः। एवं नियमः यदि आश्रियते तर्हि अतिप्रसक्तिः अपि वारयितुं शक्यते इति। अवहननाय उलूखलम् इत्यत्र चतुर्थ्यन्तशब्दार्थ एवं तदर्थवाचकशब्दार्थयोः प्रकृतिविकृतिभावः नास्ति। अवहनन उलूखलयोः प्रकृतिविकृतिभावो नास्ति इत्यतः तत्र यद्यपि तदर्थत्वं नाम अवहननार्थत्वम् उलूखलस्य वर्तते, तथापि उभयोः अर्थयोः प्रकृतिविकृतिभावाभावात् तद्वाचकयोः अवहननाय एवं उलूखलम् इति शब्दयोः चतुर्थी तत्पुरुषः नाम अवहनन उलूखल शब्दयोः चतुर्थी तत्पुरुषः न भवति इति अतिप्रसक्तिः अपि वारयितुं शक्यते इति वार्तिककारैः एवं सूत्रादुपरि इदं वार्तिकं प्रणीतं। कश्चन नियमः कर्तव्यः इति। विकृतिः प्रकृत्या तत्र पुनः शङ्का, यदि एवं स्वीक्रियेत तत्र अतिप्रसक्तिः वारयितुं शक्यते यद्यपि तथापि अन्यत्र क्लेशः स्यात्। कुत्र इत्युक्तौ अश्वघासः इत्यस्ति, तत्र अश्वाय घासः अश्वघासः इति चतुर्थी तत्पुरुषः इष्यते, किन्तु तयोः अर्थयोः अश्वघासयोः प्रकृतिविकृतिभावो नास्ति। अतः तयोः अपि तद्वाचकयोः शब्दयोः अपि चतुर्थी तत्पुरुषः न स्यात् इति तत्र क्लेशः स्यात् इति। अतः अश्वघासादीनाम् उपसङ्ख्यानम् इति पुनः यत्नान्तरं कृतं वार्तिककारैः, वार्तिकान्तरं प्रणीतं। नाम अश्वघासादीनां शब्दानां योजनं कर्तव्यं तत्र इति। यद्यपि तेषां शब्दानां प्रकृतिविकृतिभाववाचकत्वं नास्ति, तथापि तेषाम् अत्र योजनं कर्तव्यम्। अतः तेषामपि चतुर्थी तत्पुरुषः भवति इति। एतन्मतम् अवलम्ब्यैव ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति वृत्तिकृद्भिः चतुर्थी तत्पुरुषः ब्रह्मजिज्ञासा शब्दस्य आश्रितः। यतोहि अश्वघासादीनाम् इति शब्दः आकृति गणे पठितः अकृतः, अतः आकृतिगणत्वात् तत्र ब्रह्मजिज्ञासादिशब्दानामपि निवेशः भवितुमर्हति इति। अतः ब्रह्मणे जिज्ञासा ब्रह्मजिज्ञासा इति चतुर्थी तत्पुरुषः आश्रयितुं शक्यते इति। एवं चतुर्थी तत्पुरुष आश्रयणे ब्रह्मणः प्राधान्यमपि सूचितं भवति इति। अतः एवं विचिन्त्य किं वृत्तिकृद्भिः चतुर्थी तत्पुरुषः आश्रितः। अत्र व्याकरणवार्तिककाराः व्याकरणमहाभाष्यकारैः एव खण्डिताः इति एते नाम शारीरकमीमांसा भाष्यकाराः प्रदर्शयन्ति। अत्र ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा इति विग्रहप्रदर्शनेन कथं महाभाष्यकारैः वार्तिककाराः खण्डिताः इत्युक्तौ तत्र किं चतुर्थ्यन्त शब्द एवं तदर्थवाचकयोः शब्दयोः प्रकृतिविकृतिभावापन्नार्थवाचकत्वे एव चतुर्थी तत्पुरुषः इति समासः भवति इति वक्तुं पुनः वार्तिकं न प्रणेतव्यं। वार्तिकान्तरस्य अपेक्षा एव नास्ति, सूत्रेणैव तत् ज्ञापितं भवति इति। कथम् इत्युक्तौ तत्र सूत्रम् एवमस्ति, चतुर्थी तदर्थार्थ बलिहित सुखरक्षितैः इति। तत्र बलिरक्षित इति पदद्वयोः ग्रहणादेव
पदद्वयस्य ग्रहणादेव ज्ञापितं भवति इति अयं नियमः अस्ति इति ज्ञापितं भवति इति अन्यथा एतयोः पदयोः ग्रहणमेव व्यर्थं स्यात् इति बलिरक्षित इति पदयोः ग्रहणमेव व्यर्थं स्यात् तत् कथम् इत्युक्तौ कुबेराय बलिः कुबेरबलिः इति तत्र चतुर्थी तत्पुरुषः अपेक्ष्यते अस्माभिः तर्हि कुबेरार्थः एव भवति बलिः अतः तत्र तादर्थ्यसमासविधिनैव तत्र चतुर्थी तत्पुरुषः सम्भवति अतः बलिशब्दग्रहणं व्यर्थं भवति एवम् अश्वाय रक्षितं धान्यादिकम् अश्वार्थमेव भवति इत्यतः तत्रापि तादर्थ्यसमासविधिनैव चतुर्थी तत्पुरुषः सम्भवति इत्यतः रक्षित इति शब्दग्रहणं व्यर्थं भवति अतः बलिरक्षित इति शब्दद्वयं व्यर्थं सत् एवं ज्ञापयति चतुर्थ्यन्त शब्द एवं तदर्थवाचक शब्दयोः प्रकृतिविकृतिभावापन्नार्थवाचकत्वे एव चतुर्थी तत्पुरुषः इति नियमः अस्ति इति सूत्रेणैव ज्ञापितं भवति अतः कथं कथं ज्ञापितं भवति इदानीं कुबेराय बलिः एवमाचार्यः इदानीं कुबेराय बलिः इत्यत्र चतुर्थी तत्पुरुषः भवति इति वक्तुं बलिशब्दग्रहणापेक्षा नास्ति चतुर्थी तदर्थ इति शब्दाभ्यामेव तदपि उक्तं भवति तादर्थ्यसमासविधिनैव यतोहि कुबेरार्थमेव भवति खलु कुबेरबलिः अतः तेनैव तदपि उक्तं भवति एवं रक्षितम् इत्यत्रापि चतुर्थी तत्पुरुषः भवति इति वक्तुं रक्षितशब्दग्रहणं नापेक्षते तदपि तेनैव उक्तं भवति किन्तु सूत्रकारैः पृथक् एतत् पदद्वयम् उक्तं कण्ठतः उक्तं सत्यं सत्यं अहं किञ्चित् वदामि तेनैव उक्तं भवति व्यर्थं भवति इति पर्यन्तं सम्यक् अस्ति उक्तमिति कृत्वा प्रकृतिविकृतिभावः लभ्यते इति कथम् उच्यते तदर्थमेव एतैः उक्तमिति नाम अन्यथा तदेव व्यर्थं सत् ज्ञापयति इति अन्यथा पुनः वक्तव्यं नास्ति खलु पुनः यस्मात् उक्तं तस्मात् तत्र सः नियमः चतुर्थी तदर्थ चतुर्थ्यन्त शब्द तदर्थ वाचक शब्दयोः प्रकृतिविकृतिभावापन्नार्थवाचकत्वे एव चतुर्थी तत्पुरुषः भवति इति नियमः अस्ति तस्मात् तादर्थ्यसमासविधिना अनयोः बलि रक्षित शब्दयोः चतुर्थ्यन्त शब्देन सह चतुर्थी तत्पुरुषः भवितुं नार्हति अतः पुनः एतद्वयं पृथक् वक्तव्यम् इति धिया सूत्रकारैः उक्तम् इति महाभाष्यकारैः उक्तम् मम एतावत् व्यर्थम् इति पर्यन्तं ज्ञातम् अनेन पदद्वयप्रयोगेन प्रकृतिविकृतिभावः लभ्यते नाम तादर्थ्य चतुर्थी तदर्थ इत्यनेन अश्वाय रक्षितम् इत्यादौ न भवति इति सूचितं भवति तदेव मया किं किं चतुर्थी तदर्थ इत्यनेन भागेन अश्वरक्षितं कुबेरबलिः इत्यादिकं न भवति इति सूच्यते इति उच्यतां प्रकृतिविकृतिभावः लभ्यते इति कथं कुतो आचार्य कुतो न भवति नियमाश्रयणादेव खलु न भवति इति एवं परिमलकारैः लिखितं मम तु एवं भाति आचार्यः अत्र वीडियो उद्घाटयतु भो सुरेश कृष्ण वीडियो उद्घाटयतु तदर्थार्थबलिहितसुखरक्षितैः इति वर्तते खलु तत्र बलिहित बलि एवं नाम बलिशब्दग्रहणमस्ति एवं रक्षितशब्दग्रहणमस्ति तयोः पुनः नाम तदर्थ इत्यस्य इदानीं बलि रक्षितशब्दाभ्यां यः अर्थः इदानीं विवक्षितः वर्तते नाम अश्वघासः इत्यादि समासाश्रयणं तत्र विवक्षितमस्ति तदेव अत्र तदर्थ इत्यनेनापि बोध्यते चेत् तर्हि तदर्थ इति पदस्य वैयर्थ्यं स्यात् अतः तदर्थ इति पदस्य वैयर्थ्यपरिहारार्थं किं कर्तव्यम् इत्युक्तौ किं यत्र प्रकृतिविकृतिभावः वर्तते तत्रैव अयं समासः भवति इत्येतत् तदर्थ इत्यनेन गम्यते इति वदामि न भवति
नाम विपरीततया एतेन उच्यते तथैव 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 तथा किं तदर्थशब्दस्य वैयर्थ्यं नास्ति भोः। बलिहितशब्दयोः बलिरक्षितशब्दयोः एव वैयर्थ्यं भवति। यतोहि तदर्थशब्द न बलिरक्षितशब्दाभ्यां ययोः समासः विवक्षितः वर्तते इत्युक्तौ कुबेराय बलिः कुबेरबलिः इति समासः विवक्षितः। एवं तेनैव एवं अश्वघासः इत्यत्रापि समासः भवितुमर्हति। एवमेव तेनैव कथं भवितुमर्हति? रक्षितपदं नास्ति। तर्हि इदानीम् तेनैव कथं भवितुं न वदतु। अश्वायघासः इत्यत्र न अश्वायघासः इत्यत्र अश्वघासः इति समासः तदर्थपदग्रहणेन भवति इत्याशयो वा? नास्ति, केनापि न भवति। अतः एव पुनः तत्र वार्तिकान्तरं प्रणीतम् अश्वघासादीनाम् उपसङ्ख्यानम् इति। तर्हि भाष्यकारैः किं क्रियते? तदेव एतावता प्रतिपादितं मया। अग्रे तदेव इदानीं अतः तत्र नियमः अस्ति इति सूत्रेणैव लभ्यते, अतः वार्तिकं नापेक्षते इति एतावत् पर्यन्तं भाष्यकारैः खण्डितमस्ति। अग्रे पुनः शङ्का एतेन कृता खलु, नाम इदानीम् अश्वघासादीनाम् उपसङ्ख्यानम् इति वार्तिकम् अपेक्षते खलु, तत्र अश्वायघासः इति समासोपपादनार्थम् अश्वघासादीनाम् उपसङ्ख्यानम् इति वार्तिकम् अपेक्षते इति चेत् तत्र उच्यते भोः तत्र चतुर्थी समासः एव नेष्यते इति, नापेक्ष्यते इति। षष्ठी समासः एव स्वीक्रियते इति, नाम चतुर्थी समासः एव आश्रयणीयः इति कापि आवश्यकता नास्ति इति। नाम स्वरवैषम्यवारणार्थं चतुर्थी समासः एव आश्रयणीयः इति यत्किञ्चित् वक्तव्यं खलु, तथा किमपि नास्ति। षष्ठी समासमाश्रयणेऽपि स्वरवैषम्याभावात् तत्रापि षष्ठी समासः एव, अतः तत्र चतुर्थी समासः आश्रयणीयः इति कृत्वा तदनुरोधेन ब्रह्मणे जिज्ञासा इत्यत्रापि चतुर्थी समासः एव समाश्रयणीयः इति नास्ति इति। नाम तत्र अश्वघासादीनाम् इत्यत्रापि षष्ठी समासः एव स्वरवैषम्याभावात् षष्ठी समासः एव समाश्रयणीयः इति महाभाष्यकारैः कात्यायनाचार्याः वार्तिककाराः खण्डिताः इति। सूत्रानुरोधेन महाभाष्यकारैः एवम् उक्तम्। अतः सूत्रानुसारि महाभाष्यकारमतं अनुसृगता शारीरकमीमांसा भाष्यकारेण ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा इति षष्ठी तत्पुरुषः एव समाश्रितः। तर्हि ब्रह्मणः प्राधान्यं कथं? जिज्ञासा व्यावर्तकत्वात् ब्रह्मणः गुणत्वमेव स्यात्। तर्हि अग्रे भाष्ये प्रधानपरिग्रहात् तच्छेषभूतानां प्रमाणयुक्त्यादीनामपि परिग्रहः नाम प्रतिज्ञातत्वं भवत्येव। अतः अप्रतिज्ञात विचारः इति नास्ति इति उक्तं, तस्य विरोधः स्यात् इति चेत् तत्र वास्तविकं प्राधान्यं ब्रह्मणः नैव अपगच्छति षष्ठी समाससमाश्रयणेऽपि। अतः अत्र षष्ठी समासः एव समाश्रयणीयः इति सूचयितुं ब्रह्मणः जिज्ञासा इति एवम् एकेन वाक्येन विग्रहः भाष्यकारैः प्रदर्शितः इति एतावता उक्त्वा अहम् उपसंहरामि। नमस्कारः। समीचीनं समीचीनम्। इतः परम् अग्रे लक्ष्मीनारायणमहोदयः वाक्यार्थं प्रस्तौति। श्रीगुरुभ्यो नमः। गुरुचरणानां पादारविन्दयोः नमस्कारान् समर्प्य सभाध्यक्षांश्च प्रणिपत्य उपस्थितान् सर्वान् विदुषः प्रणिपत्य व्युत्पत्तिवादे अभेदान्वयबोधविचारे क्रियाविशेषणस्थले अभेदान्वयबोध औपैक आकाङ्क्षा कीदृशी इति विचारः कृतः। तद्विषये किञ्चित् उपस्थाप्यते। तत्र आदौ अभेदश्च कयोः पदार्थयोः आकाङ्क्षया भास्यते इत्युक्तौ समानविभक्तिकपदोपस्थाप्ययोः अर्थयोः अभेदान्वयबोधः इति इतः पूर्वं प्रकरणेन निरूपितः वर्तते। यथा नीलो घटः नीलघटमानया इत्यादौ तत्र अभेदान्वयबोधः सम्भवति। नीलो घटः इति व्यासस्थले समानविभक्तिकपदद्वय समभिव्याहारः अपेक्षते इत्यादिरीत्या तत्र निरूपितं। स्तोकं पचति मृदु पचति इत्यादि क्रियाविशेषणस्थलेपि अभेदान्वयबोधः अनुभूयते।
धात्वर्थे द्वितीयान्त स्तोकादिपदार्थ अभेदान्वयबोधः अनुभूयते, परन्तु तत्र समानविभक्तिकत्वं नास्ति इति कथम अभेदान्वयबोधः इति चेत् तत्र उच्यते स्तोकं पचति मृदु पचति इत्यादौ विरुद्धविभक्त्यवरुद्धपदोपस्थाप्तयोः अर्थयोः अपि अभेदान्वयबोधः आनुभविकः इति कृत्वा तत्र द्वितीयान्तपद तादृशधातुपदयोः यः सम्भव्याहारः तस्य अभेदान्वयबोध औपैक आकाङ्क्षात्वम् अङ्गीक्रियते इति। तथा च स्तोकं पचति इत्यत्र अभेदान्वयबोध औपैक आकाङ्क्षायाः द्वितीयान्तपद धातुपदयोः संभिव्याहाररूपायाः सत्त्वात् अभेदान्वयबोधः सम्भवति स्तोकाभिन्नः पाकः इति। तत्र क्रियाविशेषणस्थले च द्वितीयातिरिक्तविभक्तिः नोत्पद्यते। कुतः इत्युक्तौ क्रियाविशेषणानां कर्मत्वं क्लीबता च इत्यनुशासनेन तत्र कर्मत्वम् अतिदिष्टम्, अतः कर्मत्वार्थिका द्वितीया एव भवति क्रियाविशेषणवाचकपदोत्तरम् इति च उक्तम्। तत्र शङ्का क्रियते स्तोकं पचति। आचार्य नमस्कारः। नमस्कारः, प्रणमः। वदतु। प्रणामः। नमस्कारः। उच्यताम् वदतु वदतु। स्तोकं पचति मृदु पचति इत्यादौ यथा वा द्वितीया विभक्तिः तथा स्तोकः पाकः इत्यत्रापि विशेषणवाचकपदस्य स्तोकपदस्य द्वितीयान्तता स्यात् इति शङ्का। तत्र तदुपरि आक्षेपः स्तोकः पाकः इत्यत्र धात्वर्थविशेषणत्वं नास्ति। स्तोकः पाकः इत्यत्र पचधातोत्तरं यः घञ् प्रत्ययः तदर्थे एव खलु स्तोकपदार्थस्य अन्वयः, तथा धात्वर्थे अन्वयो नास्ति इति कृत्वा क्रियाविशेषण धात्वर्थविशेषणत्वाभावात् कथं द्वितीयान्तता आपाद्यते इति चेत् तत्र उच्यते भावकृतां साधुत्वमात्रार्थकत्वं नैयायिकैः अङ्गीक्रियते इति कृत्वा प्रयोगसाधुत्वमात्रार्थकत्वात् स्तोकः पाकः इत्यत्र पचधातूपस्थाप्य पाके एव स्तोकपदार्थस्य अभेदेन अन्वयः अङ्गीकर्तव्यः, तथा च क्रियाविशेषणत्वं स्तोकपदार्थस्य इदानीं वर्तते इति कृत्वा स्तोकं पाकः इति प्रयोगापत्तिः इति शङ्का। तत्र समाधानम् उच्यते क्रियाविशेषणानां कर्मत्वं क्लीबता च इत्यत्र क्रियापदं सार्थकप्रत्ययान्तधातूपस्थाप्य क्रियापरम्। स्तोकः पाकः इति वाक्ये यः पचधातुः सः सार्थकप्रत्ययान्तः नास्ति, तदुत्तरवर्ती प्रत्ययस्य निरर्थकत्वात्। स्तोकं पचति अतः तत्र स्तोकः पाकः इत्यत्र स्तोकपदोत्तरं द्वितीया न भवति। तादृशक्रियाविशेषणत्वं नास्ति, सार्थकप्रत्ययान्तधातूपस्थाप्य क्रियाविशेषणत्वं स्तोकपदार्थस्य नास्ति इति कृत्वा स्तोकः पाकः इत्यत्र स्तोकपदोत्तरं द्वितीयायाः आपत्तिः नास्ति। स्तोकं पचति इत्यत्र तावत् तत्र क्रिया तावत् सार्थकप्रत्ययान्तधातूपस्थाप्या वर्तते। पचधातूत्तरवर्ति तिप्रत्ययस्य सार्थकत्वात् स्तोकं पचति इत्यत्र यः स्तोकपदार्थः तद्वाचकपदस्य द्वितीयान्तता उपपद्यते इति। तथा च स्तोकं पचति इत्यत्र द्वितीयान्तता उपपद्यते, स्तोकः पाकः इत्यत्र द्वितीयायाः आपत्तिर्नास्ति इति च उक्तम्। अत्र तर्हि भावाख्यातस्थले स्तोकं स्थीयते इत्यादौ कथं द्वितीया इति शङ्का क्रियते। तत्रापि भवता निरर्थकत्वमेव अङ्गीक्रियते खलु इति चेत् तत्र समाधानम् उक्तं वर्तमानत्वादिरूप अर्थबोधकत्वं भावाख्यातस्य वर्तते इति कृत्वा सार्थकप्रत्ययान्तधातूपस्थाप्या एव तत्र क्रिया भवति, स्थानरूपा क्रिया, स्थितिरूपा क्रिया। तद्विशेषणत्वात् स्तोकपदार्थस्य तद्वाचकपदोत्तरं द्वितीया भवति, स्तोकं स्थीयते इति द्वितीयान्तता उपपद्यते इति समाधानम् उक्तम्। अत्र केचित्तु इत्यादिना केचन एवम् अस्मिन्नेव आक्षेपे, अर्थात् स्तोकः पाकः इत्यत्र स्तोकपदोत्तरं द्वितीयापत्तिः इति यः आक्षेपः कृतः तस्यैव समाधानं केचित्तुकारैः एवम् उच्यते। स्तोकं पचति स्तोकः पाकः इत्यत्र
पाकः इति घयन्तः समुदायः, घयन्तसमुदायस्यैव क्रियायां शक्तिः अङ्गीक्रियते, न तु केवलधातोः। घयन्तसमुदायस्यैव क्रियायां शक्तिः अङ्गीक्रियते। तत्र च यदि घयन्तसमुदाये क्रियायाः शक्तिः न स्यात् तदानीं पाकः अस्ति, पाकं पश्यति इत्यादि स्थले पाकपदोत्तरवर्ति सुबर्थसङ्ख्यान्वयस्य पाकपदोत्तरवर्ति द्वितीयार्थकर्मत्वस्य पाके अन्वयः न स्यात्। किमर्थम् इत्युक्तौ प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इति व्युत्पत्तिः वर्तते। तत्र पाकः इत्यत्र एकवचनं प्रत्ययः, सुप्रत्ययस्य प्रकृत्यर्थान्वितस्वार्थबोधकत्वं वक्तव्यं। सुप्रत्ययस्य प्रकृतिः घयन्तसमुदायः न तु उपचधातुमात्रम्। तर्हि सुप्रत्ययस्य या प्रकृतिः घयन्तसमुदायः तस्य तु अर्थः नास्ति, केवलं पचधातोरेव अर्थः इति स्वीक्रियते चेत् तदानीं सुबर्थ एकवचनत्वस्य पाके अन्वयः न स्यात्। एवमेव पाकं पश्य इत्यादौ अपि द्वितीयार्थकर्मत्वे द्वितीयायाः प्रकृत्यर्थान्वितस्वार्थबोधकत्वं वक्तव्यं। तत्रापि एतादृशरीत्या एव घयन्तसमुदायः एव प्रकृतिः भवति। तर्हि घयन्तसमुदायस्यैव शक्तिः अङ्गीकर्तव्या, तदानीं तदर्थान्वितस्वार्थबोधकत्वं प्रत्ययस्य द्वितीयाविभक्तिरूपप्रत्ययस्य सम्भवति इति कृत्वा घयन्तसमुदायस्यैव शक्तिः अङ्गीकर्तव्या। इदानीम् एवं तत्र शङ्का क्रियते, प्रकृत्यर्थान्वितस्वार्थबोधकत्वं प्रत्ययानाम् इति व्युत्पत्त्यनुसारेण भवता घयन्तसमुदायस्य क्रियायां शक्तिः अङ्गीकृता। तत्र या व्युत्पत्तिः प्रदर्शिता प्रकृत्यर्थान्वितस्वार्थबोधकत्वं प्रत्ययानाम् इत्यत्र प्रकृतित्वं प्रकृत्येकदेशसाधारणम् अङ्गीक्रियते। प्रकृत्यर्थान्वितः इत्युक्तौ प्रकृत्येकदेशार्थान्वितः अपि प्रकृत्यर्थान्वितः इति अङ्गीक्रियते। प्रकृतित्वं प्रकृत्येकदेशसाधारणम् अङ्गीक्रियते इति यावत्। तथा स्वीकारे स्तोकः पाकः इत्यत्र एकवचनोपात्त एकत्वस्य प्रकृत्येकदेशार्थ अन्वयेपि प्रकृत्यर्थान्वितस्वार्थबोधकत्वं सुविभक्तेः सम्भवति। एवमेव पाकं पश्यति इत्यत्रापि सम्भवति इति कृत्वा घयन्तसमुदायस्य शक्तिः मास्तु इति काचन शङ्का क्रियते। तथा सति तैः एवम् उत्तरं दीयते, एवम् अङ्गीक्रियते चेत् यत्र वस्तुतः चैत्रः पाकं पश्यति तदानीं पार्श्वस्थः कश्चन अन्यं प्रति एवं बोधयितुम् इच्छति, अयं चैत्रः पाककर्मकदर्शनाश्रयः इति। तदानीं किं वक्तव्यम् इत्युक्तौ पाकं पश्यति इत्येव तत्र प्रयोगः कर्तव्यः, परन्तु अस्मिन् स्थले पचन्तं पश्यति इति प्रयोगापत्तिः भवति। यत्र पाककर्मकदर्शन बोधन इच्छा वर्तते तत्र पाकं पश्यति इत्येव प्रयोगः कार्यः, न तु पचन्तं पश्यति इति। परन्तु भवदुक्तरीत्या प्रकृत्यर्थान्वितस्वार्थबोधकत्वं प्रत्ययानाम् इति व्युत्पत्तौ प्रकृतित्वं प्रकृत्येकदेशसाधारणम् इत्यङ्गीक्रियते चेत् पचन्तं पश्यति इत्यत्र द्वितीयार्थकर्मत्वस्य प्रकृत्यर्थान्वितत्वं सम्भवति। प्रकृत्यर्थः इत्यनेन प्रकृत्येकदेशार्थः पाकरूपः अर्थः स्वीक्रियते। तर्हि कर्मत्वे प्रकृत्येकदेशार्थः पाकः अन्वेति, तर्हि पाककर्मकदर्शनाश्रयः इत्यर्थः। पचन्तं पश्यति इत्यस्माद् वाक्यात् पाककर्मकदर्शनाश्रयः इति बोधः श्रोतुः स्यात्। अर्थात् पाककर्मकदर्शनाश्रयतया बोधनेच्छया पाकं पश्यति इति प्रयोगवत् पचन्तं पश्यति इति प्रयोगस्य प्रामाण्यं स्यात्। वस्तुतः तत्र तन्नेष्यते। अतः प्रकृतित्वं प्रकृत्येकदेशसाधारणम् इति न वक्तव्यम् इति। तत्र समाधानम् उच्यते, योग्यतापि अपेक्षिता। न श्रुतं। योग्यतापि अपेक्षिता। आम्, नाम एवं योग्यता च वर्तते, नाम पाककर्मक यत्र वर्तते तत्र आपाद्यते। आम्, एवं यत्र योग्यता वर्तते तावत्। यत्र पाके द्वित्वम् अबाधितं तद् उपरितनकोटिः वर्तते। तत्र इदानीं समाधानम् उच्यते। एवम् आक्षेपः कर्तुं न शक्यते, एकत्र विशेषणत्वेन उपस्थितस्य अन्यत्र विशेषणत्वेन अन्वयः न सम्भवति। पचन्तं पश्यति इत्यत्र भवता किम् आपादितं, द्वितीयार्थकर्मत्वे
प्रकृत्येकदेशार्थस्य अन्वयो भवतु इति, परन्तु अन्वयः न सम्भवति। किमर्थं? पचन्तम् इत्यत्र पचत्पदेन यः पाकः उपस्थापितः सः शत्रुप्रत्ययार्थकर्तरि विशेषणीभूतः वर्तते। तर्हि एकत्र विशेषणत्वेन उपस्थितस्य पाकस्य अन्यत्र द्वितीयार्थकर्मत्वे विशेषणत्वेन अन्वयः नैव सम्भवति इति कृत्वा एव अस्माभिः सा आपत्तिः वार्यते। तथा च घयन्तसमुदायस्य शक्तिः नापेक्ष्यते, धातोरेव शक्तिः भवतु। तथा च पाककर्मकदर्शनाश्रयबोधेच्छया पचन्तं पश्यति इति प्रयोगः नैव आपाद्यते इति चेत्, एवमपि यत्र एकः एव कर्ता चैत्रादिः पाकद्वयं करोति तर्हि द्वित्वं कर्तरि बाधितं पाके च अबाधितं, तत्स्थले पाकौ पश्यति इतिवत् पचन्तौ पश्यति पचमानौ पश्यति इति प्रयोगापत्तिः। कथम् इत्युक्तौ अत्र द्वितीया अपेक्षया अत्र किञ्चित् वैलक्षण्यं वर्तते। द्वितीयार्थकर्मत्वे प्रकृत्येकदेशार्थस्य अन्वयः इतः पूर्वम् आपादितः। इदानीं तावत् संख्यायाः प्रकृत्यर्थविशेषणत्वात् प्रकृत्यर्थे अन्वयः सम्भवति, प्रकृत्येकदेशार्थे पाके अन्वयः सम्भवति। तथा च एकत्र विशेषणत्वेन उपस्थिते अन्यस्य विशेषणत्वं सम्भवति इति कृत्वा प्रकृते पाकस्य कर्तृविशेषणतया उपस्थितस्य संख्याविशेष्यत्वेन अन्वये तावत् बाधकं किमपि नास्ति इति कृत्वा यत्र पाककर्त्रादौ द्वित्वादिकं बाधितं पाकादौ च तदबाधितं तत्र पचन्तौ पश्यति पचमानौ पश्यति इति प्रयोगापत्तिः। अतः घयन्तसमुदायस्यैव क्रियायां शक्तिः अङ्गीकर्तव्या इति उक्तम्। अत्र तेन इदानीम् एवमुच्यतां प्रत्ययानां प्रकृत्यर्थान्वित स्वार्थबोधकत्वम् इति नियमस्य भङ्गः एव खलु भवता मन्यते। संख्या यदि अर्थः उच्यते तर्हि अस्य नियमस्य भङ्गः कथम् उपपाद्यते? अस्य नियमस्य भङ्गः न भवति। नाम प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानाम् इति व्युत्पत्तौ प्रकृतित्वं प्रकृत्येकदेशसाधारणम् इति आक्षेप्त्रा उक्तम् इति उक्तम्। इदानीं प्रकृत्यर्थान्वित स्वार्थः नास्ति खलु अयं। स्वार्थः तावत् प्रकृत्यर्थे एव खलु अन्वेति संख्या। एवं प्रकृत्यर्थान्वितः स्वार्थः इत्युक्तौ एकत्वरूपः अर्थः, द्वित्वरूपः अर्थः न भवति खलु। प्रकृत्यर्थान्वित स्वार्थः नास्ति खलु, नाम आपाद्यते एवं। अन्वयप्रतियोग्यनियोगी साधारणम् अन्वितत्वं विवक्षित्वा तथा चेत् आपत्तिः सम्भवति। तथा उच्यते चेदेव नियमः अपि युज्यते। कर्मत्वादौ तावत् प्रकृत्यर्थान्वितत्वम् इत्युक्तौ तत्र अनियोगित्वरूपं भवति, संख्यादौ प्रतियोगित्वरूपं भवति। अतः नियमे एव अतः घयन्तसमुदायस्य शक्तिः नाङ्गीक्रियते चेत् तदानीं पचन्तौ पश्यति पचमानौ पश्यति इति प्रयोगापत्तिः भवति। नाम द्वित्वादिबोधेच्छया पाके द्वित्वान्वयबोधेच्छया पचन्तौ पश्यति पचमानौ पश्यति इति प्रयोगापत्तिः इति उक्तं। तत्र किञ्चित् उच्यते पचन्तौ पश्यति पचमानौ पश्यति इत्यत्र धातूपस्थाप्यार्थे धातूत्तरवर्ति प्रत्ययधर्मिक किञ्चिदर्थपरत्वज्ञानं प्रतिबन्धकम् इति। धातूपस्थाप्ये अर्थे अन्वयबोधं प्रति धातूत्तरवर्ति प्रत्ययधर्मिक किञ्चिदर्थपरत्वज्ञानं प्रतिबन्धकम् इति। प्रकृते पचन्तौ पश्यति पचमानौ पश्यति इत्यत्र पचधातूत्तरवर्ति शत्रुप्रत्ययस्य वा शानुच् प्रत्ययस्य वा सार्थकत्वात् तत्तद्धातूत्तरवर्ति प्रत्ययधर्मिक किञ्चिदर्थपरत्वज्ञानं नाम पचधातूत्तरवर्ति शत्रुप्रत्ययः शानुच् प्रत्ययः किञ्चिदर्थपरः कर्तृरूपार्थपरः इति यदर्थपरत्वज्ञानं वर्तते तदेव प्रतिबन्धकं भवति इति कृत्वा तत्र संख्यान्वयबोधः वार्यते इति चेत् तथा कस्यचन प्रतिबन्धकत्वं स्वीकृत्य वारणे च गौरवं भवति। तदपेक्षया घयन्तसमुदायस्यैव शक्तिः अङ्गीकर्तव्या। एवमेव एवं घञस्थले इत्येव न
भावार्थकल्युडन्तस्थलेपि एवमेव अङ्गीकर्तव्यं शोभनं पचनम् इत्यादौ अपि पचनम् इति घयन्तसमुदायस्यैव क्रियायां शक्तिः अङ्गीकर्तव्या यदि तथा नाङ्गीक्रियते तदानीं शोभनं पचनम् इत्यत्र शोभनाभिन्नं पचनम् इति अभेदानुभूतः एव न स्यात् किमर्थम् इत्युक्तौ अभेदश्च अत्र स्वप्रकृतिकविभक्तिसजातीयविभक्त्युपस्थाप्ये अर्थे एव अभेदान्वयबोधः भवति प्रकृते यः शोभनाभिन्नं पचनम् इत्यत्र पचनं तावत् पच धातुनैव उपस्थापितः शोभनम् इति सुबन्तं पदं च द्वितीयान्तं वर्तते शोभनं पचनम् अथवा प्रथमान्तं वा भवति पचधा पाकरूप अर्थप्रतिपादकः शब्दः धातुरूपः वर्तते तस्य सुप्रकृतिकत्वं नास्ति तर्हि स्वप्रकृतिकविभक्तिसजातीयविभक्तिप्रकृत्युपस्थापितत्वं नास्ति उपस्थाप्यत्वं नास्ति अर्थात् शोभनपदार्थः प्रथमान्त सुबन्तपदेन उपस्थापितः पाकरूपः अर्थस्तावत् धातुना उपस्थापितः धातुश्च सुबन्तः न भवति सुप्रकृतिः न भवति इति कृत्वा स्वप्रकृतिकविभक्तिः सुविभक्तिः तत् सजातीय सुविभक्तिप्रकृत्युपस्थाप्यः अर्थः पाकरूपः अर्थः न भवति इति कृत्वा शोभनं पचनम् इत्यादौ शोभनाभिन्नं पचनम् इति शाब्दबोधः न स्यात् अतः अपि किं कर्तव्यम् इत्युक्तौ कृदन्तसमुदायस्यैव धातौ शक्तिः नाम क्रियायां शक्तिः अङ्गीकर्तव्या तथा नाङ्गीक्रियते चेत् पूर्वोक्तरीत्या शोभनौ पचनौ इत्यत्रापि शोभनौ पचमानौ इत्यत्रापि पूर्वोक्तरीत्या दोषः भवति तत्रापि पूर्वोक्तरीत्या तत्तद्धातु उत्तरवर्ति प्रत्ययधर्मिक किञ्चिदर्थपरत्वज्ञानस्य प्रतिबन्धकत्वं स्वीकृत्य तद्वारणे च गौरवं भवति इति कृत्वा अवश्यं समुदायस्यैव शक्तिः अङ्गीकर्तव्या तत्र यदि समुदायस्य शक्तिः नाङ्गीक्रियते तदानीम् अधिकरणार्थक ल्युडन्तस्थलेपि शोभनं पचनम् इत्यत्र शोभनाभिन्नं पचनाधिकरणम् इति तत्र वस्तुतः विवक्षितः अर्थः तत्रापि शोभनाभिन्नं पचनम् इति बोधः आपादितः भवति कथम् इत्युक्तौ भवता केवलं धातोरेव क्रियार्थः इत्युक्तं समुदायस्य शक्तिः तु नाङ्गीकृता इति कृत्वा यत्र अधिकरणार्थक ल्युडन्तवाचकशब्दः वर्तते तत्रापि शोभनाभिन्नः पाकः इति इति बोधापत्तिः भवति अतः अपि ल्युडन्तसमुदायस्यैव क्रियायां शक्तिः अङ्गीकर्तव्या तत्र इदानीं शङ्का एवं यदि स्वीक्रियते चेत् अन्तिमं किञ्चित् उक्त्वा इतोपि एकस्य वाक्यार्थः अवशिष्टः एवं म्यूट् मध्ये अस्ति वदन्तु किमपि वदन्तः आसन् न सुदीर्घः विचारः परिमितेन कालेन साधयितुं न शक्यते एवम् अन्तिमकोटिः कथं तर्हि उपकुम्भं सुन्दरम् इत्यादौ उपकुम्भं सुन्दरम् इत्यत्र तत्र उपकुम्भम् इत्यत्र कुम्भसमीपम् इत्यर्थः तर्हि कुम्भसमीपम् इत्यर्थः अयं पूर्वपदार्थप्रधानः समासः तर्हि तत्र स्वप्रकृतिकविभक्तिसजातीय विभक्त्युपस्थाप्य एव अर्थे अभेदान्वयबोधः इत्युक्तौ कुम्भसमीपरूपः अर्थः पूर्वपदार्थः तस्य तावत् विभक्तिप्रकृतित्वं नास्ति इति कृत्वा तत्र अभेदान्वयबोधः न सम्भवति खलु इति शङ्कायां कृतायां तत्र समाधानम् उक्तम् अत एव तत्र उपकुम्भम् इत्यत्र उत्तरपदे लक्षणा अङ्गीकृता पूर्वपदं तात्पर्यग्राहकम् इत्यङ्गीकृतं तथा च उत्तरपदस्य तावत् विभक्तिप्रकृतित्वं वर्तते इति कृत्वा स्वप्रकृतिकविभक्तिसजातीयविभक्त्युपस्थाप्यत्वम् अन्यस्य अर्थस्य सम्भवति इति कृत्वा अभेदान्वयबोधः सम्भवति इति उक्तम् अन्तिमः विचारः तथा च घयन्तसमुदायस्यैव क्रियायां शक्तिः अङ्गीकर्तव्या तर्हि अत्र दीधितिकृत् विरोधः आगच्छति खलु इति नाम संयोगविभागादिपदानां नैमित्तिकसंज्ञात्वनिराकरणं तैः कृतं संज्ञा त्रिविधा नैमित्तिकी औपाधिकी नैमित्तिकी पारिभाषिकी औपाधिकी च इति नैमित्तिकी औपाधिकी पारिभाषिकी च इति संज्ञा त्रिविधा वर्तते नैमित्तिकी नाम जात्यवच्छिन्नसङ्केतवती नैमित्तिकी संज्ञा अनुगत उपाध्यवच्छिन्नसङ्केतवती औपाधिकी संज्ञा नाम उभयावृत्तिधर्मावच्छिन्नसङ्केतवती औपाधिकी संज्ञा आधुनिक संकेत एव पारिभाषिकी संज्ञा इत्युच्यते
अत्र नैमित्तिकसंज्ञात्वं नाम जात्यवच्छिन्नसङ्केतवत्वम् इत्यर्थः। तेषाम् अयम् आशयः संयोगः इत्यत्र सम्पूर्वकयुजुधातोः घयन्तः सम्पूर्वकयुजुधातोः घया निष्पन्नः अयं शब्दः संयोगः इति। एवं विभागः इत्यत्रापि विपूर्वकभजधातोः घञ् प्रत्यये कृते विभागः इति शब्दः व्युत्पन्नः। तत्र सम्पूर्वकयुजुधातोरेव संयोगरूपः अर्थः लभ्यते इति कृत्वा घयन्तस्य शक्तिः नापेक्ष्यते इति घयन्तसमुदायः नैमित्तिकसंज्ञावान् न भवति इति तैः प्रतिपादितम्। एवमेव विभागशब्दस्थलेपि एवमेव तैः उक्तम्। तर्हि भवता तु घयन्तसमुदायस्य ल्युडन्तसमुदायस्य क्रियायां शक्तिः अङ्गीक्रियते चेत् तेषां विरोधः आगच्छति खलु इति चेत् तत्र समाधानम् उक्तं। न हि कस्यचित् ग्रन्थकृतः विपरीतलेखनं युक्तिबलाद् वस्तुसिद्धौ बाधकम् इति। नाम तैः एवं लिखितमिति कृत्वा अस्माभिः यत् युक्तिबलात् साधितं तत्र इदं बाधकं न भवति। अस्माभिस्तु साधितं युक्तिबलात् साधितम्, अनङ्गीकारे दोषाश्च प्रतिपादिताः। तैः एवं लिखितमिति लेखनमात्रेण बाधः न भवति इति केचित् मतं समापितं। तथा च यत्र धातुमात्रे क्रियायां धातुमात्रस्य क्रियायां तात्पर्यं तत्र तद्विशेषणवाचकपदस्य द्वितीयान्तता, यत्र कृदन्तस्य क्रियायां तात्पर्यं तदानीं कृदन्तसमानविभक्तिकत्वमेव तद्विशेषणवाचकस्य पदस्य स्तोकः पाकः इत्यादौ। तत्र किं प्रमाणम् इत्युक्तौ कातन्त्रपरिशिष्टकृता एवम् उक्तमस्ति। कथं स्तोकः पाकः इति प्रश्नं कृत्वा कृदन्तविशेषणत्वात् इति समाधानं तैः उक्तं। तर्हि कृदन्तस्य क्रियायां शक्तिः वर्तते इत्यत्र कातन्त्रकृतां तत्र इदं सम्मतिः वर्तते इति प्रदर्शितं। यत्र तु कृदन्तं पदं प्रयुक्तं तात्पर्यं तु धातुमात्रस्य एव क्रियाबोधने तात्पर्यं तत्र द्वितीयान्तता स्वीक्रियते। तद्विशेषणवाचकपदस्य द्वितीयान्तत्वम् अङ्गीक्रियते। यथा स्तोकम् ओदनस्य पाकः इति उदाहरणं। स्तोकम् ओदनस्य पाकः इत्यत्र घयन्तः शब्दः प्रयुक्तः, परन्तु धातुमात्रस्य एव क्रियायां तात्पर्यं वर्तते इति कृत्वा स्तोकम् इति तद्विशेषणवाचकपदस्य द्वितीयान्तता उपपद्यते इति एतत् कारणात् उक्तं समाप्तम्। एतावदुक्त्वा समीचीनं। नमस्कारः। इतः परम् अत्र मीमांसायां वाक्यार्थं प्रस्तौति श्रीवत्समहोदयः। आचार्यः राम राम। पूर्वं वाक्यार्थे कश्चन प्रश्नः आगतः। नाम मया तत्र परिमलानुरोधेन ब्रह्मणः जिज्ञासा इति विग्रहप्रदर्शनस्य कृत्यम् उक्तं। तत्र चतुर्थी तदर्थबलिहितसुखरक्षितैः इति पाणिनीयं स्मरणमस्ति। तत्र वार्तिककारैः कात्यायनाचार्यैः चतुर्थी तदर्थमात्रेण इति चेत् सर्वप्रसङ्गः अविशेषात् इति तत्र अनुपपत्तिं प्रदर्श्य, ततः परं विकृतिः प्रकृत्या इति चेत् इति तत्र प्रकृतिविकृतिभावापन्नार्थवाचकत्वे एव तयोः चतुर्थ्यन्तशब्द तदर्थवाचकशब्दयोः चतुर्थी तत्पुरुषः भवति इति कञ्चन नियमं कृत्वा नियमः कृतः। एवम् अश्वघासादीनाम् उपसङ्ख्यानम् इत्यपि वार्तिकान्तरम् आरब्धम् इति तत्र भाष्यकारैः महाभाष्यकारैः एवं खण्डितं। तत्र पुनः वार्तिकान्तरं नारम्भणीयं, सूत्रेणैव तत् ज्ञापितं भवति, नियमः ज्ञापितो भवति। बलि रक्षित पद द्वयग्रहणादेव तत्र नियमः एवमस्ति इति ज्ञापितं भवति। अतः पुनः वार्तिकं नारम्भणीयम् इति मया उक्तं। तत्र कथं ज्ञापितं भवति इति आचार्यैः पृष्टं। व्यर्थं सत् तत् ज्ञापितं भवति इति मया उक्तं। तावदेव। इतोपि किञ्चित् वक्तव्यं वा इति। इदानीं सूत्रं किं वर्तते? चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः इत्यस्ति। तदर्थ इति यदा उच्यते तदा बलिः गोभ्यो बलिः गवार्थः सः बलिः भवति न वा? एवं भवति। तदर्थ इत्यनेनैव ग्रहणं जातम्। एवं जातं। मम जिज्ञासा एतदासीत्, प्रकृतिविकृतिभावापन्नत्वं कथमिति। प्रकृतिविकृतिभावबोधकत्वं तयोः पदयोः कथं लभ्यते इति व्यर्थं सत् ज्ञापयति इति उक्तं। तद् व्यर्थं भवतु,
तावता कथं प्रकृतिविकृतिभावबोधकत्वं कथं लभ्यते? एवं वदामि तदर्थ इति यदा सामान्यतः गृह्यते तदा गोभ्यः रक्षितं यत् तृणादि तदपि गवार्थं भवति, गोभ्यः यः बलिः सोऽपि गवार्थः भवति। एवञ्च तदर्थग्रहणेनैव तयोरपि ग्रहणे सिद्धे पृथग्ग्रहणम् अत्र विवक्षाविशेषं ज्ञापयति। विवक्षाविशेषः इत्युक्ते यूपाय दारु इत्यादौ दारु प्रकृतिः, यूपः कार्यं प्रकृतिः, तर्हि प्रकृतिविकृतिभावे प्रकृतेः यत् विकृत्यर्थत्वं कार्यार्थत्वं तादृशं तादर्थ्यं विशिष्य अत्र विवक्षितम् इति। एवं यदि स्वीक्रियते तदा गोभ्यः रक्षितं तृणं यदस्ति तत्र प्रकृतिविकृतिभावे तादर्थ्यं नास्ति खलु, अतः तस्य कृते पृथग्ग्रहणं सार्थकं भवति। एवञ्च एतद् ग्रहणं ज्ञापकं भवति, बलिरक्षितग्रहणं ज्ञापकं भवति, तादर्थ्यं प्रकृतिविकृतिभावे यत् विकृत्यर्थत्वं प्रकृतौ तादर्थ्यमस्ति तादृशं तादर्थ्यम् अत्र विवक्षितम् इति। साक्षात् प्रकृतिविकृतिभावः इति अर्थः न लभ्यते। कश्चन विवक्षाविशेषः अस्ति इति ज्ञाप्यते। यादृशविवक्षादरेण बलिरक्षितपदयोः सार्थक्यं सम्भवति, तादृशविवक्षाविशेषस्य आदरणम् उचितम्। समीचीनं। स च विवक्षाविशेषः येनं विना नान्यः सम्भवति इति। तत्रापि वार्तिककारैः अश्वघासादिषु चतुर्थी समासस्य एवमेवम् अश्वघासादीनाम् उपसंख्यानं भाष्यकारैस्तु चतुर्थी समासः नापेक्षते, षष्ठी समासः एव भवतु, स्वरवैषम्य दोषः नास्ति इति किमपि नास्ति। श्रीवत्सः सुरेश कृष्ण वीडियो मध्ये आगच्छतु, वदतु। श्रीगुरुभ्यो नमः। 20 निमेषाः। आमाम्। अधुना लघुचन्द्रिकायां पञ्चममिथ्यात्व निरूपणान्ते केचित्तु इत्यादिना किञ्चित् लक्षणान्तरं निरूप्य तस्य नाम केषाञ्चिन् मते किम् अस्ति इत्युक्तौ प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वम् इति यन्मिथ्यात्वं वर्तते तदेतन्न निरूपयितुं शक्यते इत्यतः लक्षणान्तरं केचित्तु कार्यैः कृतम् इति आपादनं कृत्वा तदुत्तरं तथा विवक्षा नास्ति, इदं तु लक्षणान्तरमेव इति निरूपणशैली तत्र वर्तते। तद्यथामति अत्र अनुद्यते। तत्र आदौ द्वितीयं मिथ्यात्वं विवरणपक्षानुसारेण प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वरूपम् इत्युक्तं। तस्य च स्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वम् इत्यर्थे पर्यवसानं भवति। इदानीम् एवम् उच्यते चेत् अयं यः अत्यन्ताभावः सः व्यावहारिको वा प्रातीतिको वा यदि गृह्यते, नाम स्वसमानाधिकरणः अत्यन्ताभावस्तु न निरूपयितुं शक्यते इति पूर्वपक्षिणाम् आशयः वर्तते। अतः तन्मनसि निधाय स्वसमानाधिकरणः यः अत्यन्ताभावः सः व्यावहारिको वा प्रातीतिको वा इति वाच्यं। तथा उच्यते चेत् प्रकृत नाम प्रपञ्चस्य मिथ्यात्वसिद्धिर्न स्यात्, तथा च अर्थान्तरं प्रसज्येत इति आपादनं कृत्वा पारमार्थिकत्वमेव अत्यन्ताभावस्य स्वीकर्तव्यम् इति आनीतम्। यदि पारमार्थिकत्वं स्वीक्रियते अत्यन्ताभावस्य तर्हि तस्य ब्रह्मात्मकता वाच्या, तथा च ब्रह्मात्मकत्वे नाम स्वसमानाधिकरणः यः अत्यन्ताभावः सः इदानीम् अत्यन्ताभावस्य पारमार्थिकत्वस्वीकारे ब्रह्मात्मकत्वात् ब्रह्मवृत्तित्वं नास्ति। अतः स्वसमानाधिकरण्यम् अत्यन्ताभावे प्रतिपन्नोपाधौ इति किल अस्ति, स्वसमानाधिकरणे स्वप्रकारकधि
विशेष्यनिष्ठ इति किल अन्ततो गत्वा तस्य निष्कर्षस्तु यावत् एवं किल? भावप्रतियोगित्वम् इति शास्त्रिणः स्वप्रकारकधीविशेष्यनिष्ठ अत्यन्ताभावप्रतियोगित्वं किल विवक्षितम्। एवं तथैव वर्तते। अनन्तरं किञ्चित् किञ्चित् तथा अनतिप्रयोजनकम् इति मत्वा निष्कास्य उच्यते। तदा इदानीं स्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वं मिथ्यात्वम् इति यदा पर्यवसन्नं स्वरूपं साध्यस्वरूपं यदा पर्यवसन्नं तदा तु अयं यः अत्यन्ताभावः सः ब्रह्मात्मकः इति कृत्वा स्वसामानाधिकरण्यं तस्मिन् अत्यन्ताभावे न निरूपयितुं शक्यते इति भविष्यति। अभेदात् प्रतिपन्नोपाधिनिष्ठत्वं न सम्भवति इत्यपि वक्तुं शक्यते। समानाधिक तदपि न सम्भवत्येव। प्रतिपन्नोपाधिपदेन यदा ब्रह्म स्वीक्रियते तदा तन्निष्ठत्वं ब्रह्मात्मकस्य भवति। तदभिन्नस्य अत्यन्ताभावस्य न निरूपयितुं शक्यते इति कृत्वा स्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वरूपं मिथ्यात्वं न सम्भवति इति आक्षेपः तिष्ठति। तत्र समाधानार्थं एभिः किं क्रियते इत्युक्तौ तत्र स्वाश्रय आवृत्तिः सन् स्वानधिकरणवृत्तिः यः तदन्यः यः अत्यन्ताभावः तत्प्रतियोगित्वं मिथ्यात्वम् इति निरूपणं कुर्वन्ति। इदानीम् अत्र वस्तुतः स्व असमानाधिकरणः यः अत्यन्ताभावः तत्प्रतियोगित्वं मिथ्यात्वम् इत्येव वक्तुं शक्यते। अत्र असमानाधिकरण्यं पुनः उच्यतां। स्व असमानाधिकरणः यः अत्यन्ताभावः तत्प्रतियोगित्वम् इत्येव वक्तुं शक्यते। कथं मिथ्यात्वं भवति? अन्यथा उक्तं स्व असमानाधिकरण अन्यः यः अत्यन्ताभावः तत्प्रतियोगित्वं मिथ्यात्वम् इति वक्तुं शक्यते। अत्र असमानाधिकरण्यं द्वेधापि निरूपणीयम् इति आशयः अस्ति। नाम स्वाश्रय आवृत्तिः एवं स्वानधिकरणवृत्तित्वम् इति द्वयमपि अत्र इदं विशिष्टम् अत्र प्रवेशनीयमस्ति। नाम स्वाश्रय आवृत्तित्वविशिष्टं स्वानधिकरणवृत्तित्वविशिष्टं च यत् तद्भिन्नः यः अत्यन्ताभावः तत्प्रतियोगित्वं मिथ्यात्वम् इत्येवं वक्तव्यम् इति आशयः। एकत्र किञ्चित् समन्वयं करोतु। समन्वयः क्रियताम्। आमामाम्। इदानीम् अत्र दृष्टान्ते समन्वयं प्रदर्शयामि। संयोगादिर्दृष्टान्तः इति उक्तम्। अयं शुक्तिरूप्ये प्रसिद्धे शुक्तिरूपेण भवति। अतः संयोगादिर्दृष्टान्तः इत्युच्यते। भवति प्रथमतः संयोगादौ यदा मिथ्यात्वं न सिद्धं तदापि इदं साध्यं तु प्रसिद्धम्। कथम् इत्युक्तौ इदानीं स्वपदेन इदानीं संयोगः गृह्यते चेत् स्वाश्रयः इत्यनेन घटः स्वाश्रयवृत्तित्वमेव अस्य संयोग अत्यन्ताभावस्य नाम कृष्णसंयोग अत्यन्ताभावस्य स्वाश्रयवृत्तित्वमेव अस्ति। स्वाश्रय आवृत्तित्वं नास्ति इति कृत्वा तत्र विशेषणाभावप्रयुक्तविशिष्टाभावमादाय नाम स्वाश्रय आवृत्तिः सन् स्वानधिकरणवृत्तिः यः तदन्यः इत्यनेन संयोगात्यन्ताभावः ग्रहीतुं शक्यते। नाम संयोगात्यन्ताभावस्य अव्याप्यवृत्तित्वात्। अतः तादृश अत्यन्ताभावप्रतियोगित्वं संयोगे अस्ति इति कृत्वा साध्यं प्रसिद्धम् इति वक्तुं शक्यते इति आशयः। अत्र स्व असमानाधिकरण अन्यः यः अत्यन्ताभावः तत्प्रतियोगित्वम् इत्येव अन्ततो गत्वा अर्थः पर्यवसितः। अत्र असामानाधिकरण्यम् इत्यत्र स्वाश्रय आवृत्तित्वम् इत्येतावदेव उच्यते चेत् असामानाधिकरण्यं द्वेधा निरूपयितुं शक्यते। सर्वस्यापि अभावः प्रतियोगी व्यधिकरणो वा प्रतियोगी समानाधिकरणो वा भवत्येव। अतः भयभेदः कुत्रापि भेदद्वयं कुत्रापि न भवति। प्रतियोगी व्यधिकरणभेद प्रतियोगी समानाधिकरणभेद उभयवत्वं कस्मिन्नपि अभावे न भवति, कस्यापि अभावे न भवति इति सर्वस्यापि एतादृश अभावप्रतियोगित्वम् आयाति। एवं किल? परिष्कारस्य मूलभूतं चिन्तनम् एवं वा इति। एवं वा? मिथ्यात्वविवक्षया इदं साध्यं साधयितुम् इदं साध्यं निर्दिष्टं वर्तते। अतः वक्तुं शक्यते नाम प्रतियोगिव्यधिकरणभेदः न निविष्टः खलु।
किं भोः? प्रतियोगिव्यधिकरणभेदः न निविष्टः इति। भेदद्वयं वा विशिष्टभेदः निविष्टो वा? विशिष्टभेदः निविष्टः वर्तते। असामानाधिकरण्यस्य ध्रुवद्वयं वर्तते। तद्वयं विशिष्टभेदश्चेत् भेदप्रतियोगितया विशिष्ट तादृशविशिष्टम् एवं अत्र विशिष्टभेदश्चेत् अन्यः अर्थः। एवं आमाम्। विशिष्टभेदः निवेशितश्चेत् अन्यः तदा अर्थः। मिथ्यात्वं सिद्ध्यति। यदा भेदद्वयं निवेश्यते तदा तु मिथ्यात्वसिद्धिर्न स्यात्। विशिष्टं कुत्र प्रसिद्ध्यति? विशिष्टं भवति वा? भवति, पटादौ प्रसिद्धम्। इदानीं स्वपदेन घटं स्वीकुर्मश्चेत् घटाश्रयः भवति कपालः, तदवृत्तिः भवति इदानीं पटः। किम् उच्यते भोः? नाम प्रतियोगी नाम स्वाश्रय अवृत्तित्वं स्वपदेन किं गृहीतम्? स्वपदेन घटः गृह्यते चेत् घटाश्रयः कपालः, तदवृत्तित्वं पटादौ। अथ च स्वानधिकरणं भवति तन्तुः, तद्वृत्तित्वं च पटादौ अस्ति इति कृत्वा स्वाश्रय अवृत्तित्व विशिष्टं यत् स्वानधिकरणवृत्तित्व विशिष्टम् इत्यनेन पटादिः ग्रहीतुं शक्यते। तदन्यः यः अत्यन्ताभावः इत्यनेन संयोगात्यन्ताभावः स्वीक्रियते। तादृश अत्यन्ताभाव प्रतियोगित्वं च संयोगादौ अस्ति इति कृत्वा साध्यस्वरूपं निर्वहति। तस्य स्वाश्रय अवृत्तित्वम् अभावमेव आदाय भवता वक्तुं शक्यते खलु? पटस्य स्वाश्रयावृत्तित्वं कथम्? नाम घटाश्रय अवृत्तित्वम् अस्ति। घटाश्रयः यः कपालः तदवृत्तित्वं वर्तते पटस्य। इदानीं घटाश्रय आवृत्तिः स्वाश्रय आवृत्तिः सन् स्वानधिकरणवृत्तिर्यः इति एकः अभावः दर्शयितुं शक्यते। घटाभावः एव सम्भवति खलु। शक्यते। नाम अभावे विवक्षा नास्ति। संयोगाभावः स्वाश्रय द्रव्य अवृत्तिरपि भवति। अवृत्तित्व न वृत्तित्व अत्यन्ताभावः वा? आवृत्तिर्न भवति, वृत्तिर्भवति, अतएव तस्य वारणं जातम्। नाम स्वानधिकरणवृत्तित्वस्य सत्त्वेपि स्वाश्रय अवृत्तित्वस्य अभावात् आमाम् तद्भिन्नत्वम् आयाति इति। संयोग अत्यन्ताभावे तद्भिन्नत्वम् आयाति इत्युच्यते। इदानीं स्वाश्रय अवृत्तित्व विशिष्टं स्वानधिकरणवृत्तित्व विशिष्टं च एकं वाच्यं खलु, तत् पटादिः गृहीतः। पटादिर्वा घटाद्यभावो वा गृह्यते। किमपि ग्रहीतुं शक्यते, यः कोऽपि ग्रहीतुं शक्यते, तत्र निर्बन्धः नास्ति। संयोगाभावे अत्यन्ताभावे तु वर्तते। आम् आम्, संयोग अत्यन्ताभावे अस्ति, तत्प्रतियोगित्वं च संयोगादौ अस्ति इति कृत्वा साध्यस्वरूपं तत्र प्रसिद्धम् इति आनीति। अत्र इदानीं तथा च इदानीम् अत्र अनुमाने व्याप्यवृत्तिघटत्वादिकं पक्षीकर्तव्यम् इत्युक्तम्। अत्र अनुमाने व्याप्यवृत्तिघटत्वादिकं पक्षीकृत्य स्वाश्रय आवृत्तिः स्वानधिकरणवृत्तिश्च यः तदन्यः यः अत्यन्ताभावः तत्प्रतियोगित्वं मिथ्यात्वम् इति वाच्यम् इत्युक्तम्। एवञ्च तादृशः अभावः घटत्वादेः एतावता अनुमानात् न सिद्धः अस्ति। अनुमानसङ्कोचः न जातो वा भवताम्? इदानीं जगन्मिथ्या इत्येव खलु आरब्धम्। इदानीम् अंशित्वानुमानं यथा प्रत्येकं पक्षीकृत्यापि प्रपञ्चस्य मिथ्यात्वं अंशित्वानुमानेन यथा साधनं क्रियते खलु, तद्वत् इदमप्यनुमानम् इति वाच्यं। तद्वत् नास्ति भोः। इदं प्रत्येकं वा विप्रतिपत्तिः इति पक्षः मिथ्या न वा इतिवत् योजनीयम् इति तथा उच्यते चेत् चिन्ता नास्ति। भवता किम् उक्तं? व्याप्यवृत्तिघटत्वादिकमेव पक्षीक्रियते इति भवता उच्यते। प्रत्येकं पक्षः इति उच्यते चेत् प्रश्नः नास्ति। तदेव इदानीं व्याप्यवृत्तित्वविशिष्टं घटत्वादिकं पक्षीकृत्य तत्र स्वाश्रयावृत्तित्वविशिष्टस्वानधिकरणवृत्तित्वविशिष्टः यः स्वाश्रयावृत्तित्वविशिष्टं यत् स्वानधिकरणवृत्तित्वविशिष्टं तदन्यः यः अत्यन्ताभावः तत्प्रतियोगित्वं साध्यते चेत् घटत्वादीनां मिथ्यात्वं सिद्ध्यति। समीचीनम् इति जगतः सर्वस्य कथं मिथ्यात्वम्? एवं प्रत्येकं पक्षीकृत्य वाच्यं यथा शुक्तिरूप्यं। परन्तु व्याप्यवृत्ति एव खलु पक्षः, अव्याप्यवृत्त्यादिकं नागच्छति खलु अत्र। इतः परं घटत्वादिषु तत्साध्यं सिद्धं चेत्
ततः पश्चात् तद्दृष्टान्तेन घटादिकं पक्षीकृत्यापि तादृश अत्यन्ताभावप्रतियोगित्वं साधयितुं शक्यते इति। न व्याप्यवृत्ति घटत्वादीनां दृष्टान्तत्वं स्वीकृत्य अव्याप्यवृत्तिपदार्थस्य कथं मिथ्यात्वं साध्यते? भवति साध्यमस्ति खलु। नाम दृष्टान्तः व्याप्यवृत्ति वा अव्याप्यवृत्ति अस्तु। अव्याप्यवृत्तौ साध्यं सिद्धमित्येव वक्तुं शक्यते। अव्याप्यवृत्तौ साध्यं सिद्धं न विवक्षितं साध्यं तु न सिद्धम्। अत एव संयोग मिथ्यात्वं सिद्धमिति न, इदं साध्यमात्रं सिद्धं। साध्यमात्रं तत्र अस्ति, विवक्षितमिथ्यात्वसिद्धिस्तु न जाता। अतः पुनः घटादिकं पक्षीकृत्य तत्र अनुमानान्तरं वक्तव्यमेव भवति। अनुमानान्तरे साध्यं किं भवति? स्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वम् इत्येव साध्यं भवति। तत्तु अन्यत् साध्यम्, इदं न भवति। तर्हि अनेन अनुमानेन न जातं। नाम अत्र अव्याप्यवृत्त्यत्यन्ताभाव अप्रतियोगित्वं पक्षे विशेषणं देयम् इति उक्तम् अग्रे। समीचीनं भोः। प्रश्नः कः आसीत्? अनया रीत्या सर्वस्य जगतः मिथ्यात्वं कथं सिद्ध्यति? न सिद्ध्यति। मास्तु। इदानीं प्रत्येकं वा विप्रतिपत्तिः इत्यत्र यस्मिन् कस्मिंश्चित् विषये यदा विप्रतिपत्तिरस्ति तदर्थं मिथ्यात्वानुमानप्रयोगः अयं क्रियते। एतदुपरि इदानीं तथा च एवं साध्यप्रसिद्ध्यर्थम् आवृत्त्यन्तं। तथा च इदानीम् एतदुपरि इदानीं प्रश्नः कः जायते इत्युक्तौ स्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वं मिथ्यात्वम् इत्यस्य अयं परिष्कारः। नाम एवमेव विवक्षा कर्तव्या इति केचित्तुकाराणाम् आशयः वर्तते। परन्तु यस्मात् सिद्धान्ते पूर्वत्रैव अस्माभिः तत्र व्यवस्था कृता वर्तते। नाम ब्रह्मात्मकः अत्यन्ताभावः कथं भवति इत्युक्तौ स्वसमानाधिकरण अत्यन्ताभावत्वविशिष्टोपलक्षितरूपेण विशिष्टः यः अभावः तदुपलक्षितरूपेण ब्रह्मात्मकत्वम् उच्यते। अपि तु सप्रतियोगिकत्वेन रूपेण ब्रह्मात्मकता तु अस्माभिः नोच्यते इति कृत्वा तस्य ब्रह्मवृत्तिता निरूपयितुं शक्यते। पुनः उच्यताम्। नाम ब्रह्मात्मकत्वम् अत्यन्ताभावस्य कथम् उच्यते इत्युक्तौ सप्रतियोगिकत्वेन रूपेण अथवा तादृश अभावत्वविशिष्ट उपलक्षितरूपेणैव ब्रह्मात्मकत्वम् उच्यते। अभावत्वविशिष्ट उपलक्षित इत्यस्य कोऽर्थः? अभावत्वविशिष्टः यः अभावः तदुपलक्षितं यत् स्वरूपं तदात्मकतया तेन रूपेण ब्रह्मरूपता तस्य पारमार्थिकत्वं वा उच्यते। अभावोपलक्षितं स्वरूपम् इति किमुच्यते? ब्रह्मैव वा? आं ब्रह्मैव उच्यते। तर्हि अभावस्य अधिकरणात्मता न आयाति। अभावोपलक्षितस्वरूपस्य स्वरूपं ब्रह्म। तर्हि अभावस्य अधिकरणात्मकत्वं कथम् आगतम्? एवं न वक्तव्यम्। अभावत्वविशिष्टतादात्म्यापन्नं यत् अभावस्वरूपं विशेष्यं तस्य ब्रह्मणा अत्यन्ताभेदः वक्तव्यः। नाम अभावत्वविशिष्टं विशिष्टतादात्म्यापन्नं यत् स्वरूपं विशेष्यमात्रम् अभावस्वरूपं तदुपलक्षितरूपं तदुपलक्षितमिति न, तदुपलक्षितम् इति मास्तु। विशिष्टतादात्म्यापन्नं यत् स्वरूपं स्वरूपस्य विशिष्टस्य च अस्माभिः तादात्म्यम् अङ्गीक्रियते खलु। तादृशस्वरूपं ब्रह्मात्यन्ताभिन्नं विशिष्टरूपं तु ब्रह्म तादात्म्यापन्नम्। अभावत्वविशिष्टरूपेणैव अभावस्य सप्रतियोगिकत्वं। समीचीनं वा? एवञ्च येन रूपेण तस्य सप्रतियोगिकत्वं तेन रूपेण तस्य ब्रह्म तादात्म्यापन्नत्वं न तु ब्रह्मात्यन्ताभिन्नत्वम्। एवञ्च तादृशविशिष्टस्वरूप तादात्म्यापन्नं यत् अभावीयं स्वरूपमस्ति विशेष्यस्वरूपं तत् इदानीं ब्रह्मणा सह अत्यन्ताभिन्नं भवति इति कृत्वा वृत्तित्वं न तादृशब्रह्मवृत्तित्वम् अत्यन्ताभावस्य न निरूपयितुं शक्यते इति पूर्वत्र उक्तमासीत्। परन्तु इदानीं तादृश अभावत्वविशिष्टं यत्
तेन रूपेण नाम अभावत्व विशिष्टत्वेन रूपेण अभावस्य तु ब्रह्म तादात्म्यापन्नता एव वर्तते इति कृत्वा ब्रह्मवृत्तित्वम् अत्यन्ताभावस्य निरूपयितुं शक्यते इति कृत्वा स्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वरूपं मिथ्यात्वं निरूपयितुं शक्यते एव इति उक्तम्। तादात्म्यस्य भेदघटितत्वात् भेदघटितत्वात् आम् भेदघटितत्वात् ब्रह्मवृत्तित्वं तस्मिन् सम्भवति इति यानि इदानीम् इदानीं महोदय सङ्ग्रहेण समापयतु। आम् आम् इदानीम् एतदुपरि कः प्रश्नः जायते इत्युक्तौ यदि एवं रीत्या निरूपणं क्रियते तर्हि संयोगादिषु संयोगादिषु कथं साध्यसिद्धिर्भवति इति शङ्कायां नाम शुक्तिरूप्यादिरेव दृष्टान्तः इति वक्तुं शक्यते खलु न माध्वमते शुक्तिरूप्यस्य अलीकत्वात् उपरितनाकोटिः माध्वमते शुक्तिरूप्यस्य अलीकत्वात् तत्र स्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वं नैव सिद्धं खलु इति नाम दृष्टान्ते साध्य वैकल्यपरिहारार्थम् एवं रीत्यैव साध्य निवेशः कर्तव्यः इति उपरितनाकोटिः। तथा एभिः किं समाधानमुच्यते इत्युक्तौ शुक्तिरूप्यादेः यस्मात् प्रात्यक्षिकी प्रतीतिरस्ति तस्मादेव तस्य असद्विलक्षणत्वं सिद्धं तथा च असद्विलक्षणत्वे सिद्धे तस्मिन् प्रतिपन्नोपाधौ स्वसमानाधिकरणात्यन्ताभावप्रतियोगित्वमपि निरूपयितुं शक्यते। अतः तद्दृष्टान्तीकृत्य प्रकृतानुमानं नाम विमतं प्रतिपन्नोपाधौ तरीकालिकनिषेधप्रतियोगी दृश्यत्वादित्यनुमानं प्रवर्तयितुं शक्यते इति समाधानम् उक्तम्। यदि एवं नाभ्युपगम्यते तर्हि त्वयापि यदा संयोग नाम केचित्तु कारैरपि यदा संयोगादिकं पक्षीकृत्य मिथ्यात्वं साधनीयम् एतादृश मिथ्यात्वं साधनीयम् इति विवक्षा वर्तते। अतः शुक्तिरूप्यादिरेव दृष्टान्तः वाच्यः शुक्तिरूप्यादीनां च एतादृशं साध्यं तु पूर्वं न सिद्धम् इति कृत्वा पुनः भवतां मतेपि एवं क्लेशः स्यात् नाम त्वयापि एवमेव वाच्यं नाम प्रत्यक्षविषयत्वान्यथा अनुपपत्या तस्य असद्विलक्षणत्वं वाच्यम् असद्विलक्षणत्वं यदा सिद्धं तदा तु स्वसमानाधिकरणात्यन्ताभावप्रतियोगित्वमपि शुक्तिरूप्यादेः वर्तते इति कृत्वा तद् इत्येवं रीत्या नाम सिद्धान्तिना या रीतिः आश्रिता सैव रीतिः केचित्तु कारैरपि आश्रयणीया इति उक्तम्। परन्तु संयोगस्य पक्षत्वमेव न सम्भवति खलु केचित् काराणां मते अव्याप्यवर्ति अत्यन्ताभाव अप्रतियोगित्वरूप पक्षविशेषणमेव नास्ति खलु पक्षाप्रसिद्धिः भवति। अत एव इदानीं प्रकारान्तरेण अत्र निवेशः क्रियते नाम व्याप्यवृत्तित्वविशिष्टं विशिष्टघटत्वादिकम् अथवा अव्याप्यवृत्तिः यः अत्यन्ताभावः तद् अप्रतियोगित्वविशिष्टं वा पक्षीकृत्य तत्र स्वसमानाधिकरण अत्यन्ताभावप्रतियोगित्वं साध्यम् इति निर्दिष्टम्। इदानीं संयोगादिषु तत् साध्यं तदा तन्न निवेश्यते इति वक्तुं शक्यते। अनुमानान्तरेण सिद्ध्यति भोः अस्मिन् अनुमाने तदेव नाम तदा तस्य निवेशः नापेक्षते इत्येव नास्ति। अतः एवं रीत्या संयोगादिषु अपि तादृशसाध्यं पर्यवस्यति घटत्वादिषु अपि पर्यवस्यति इति कृत्वा श्रमः नास्ति इति कृत्वा विवरणकारैः यदुक्तं प्रतिपन्नोपाधौ तरीकालिकनिषेधप्रतियोगित्वम् इति तत् साधु एव तस्य परिष्कारः एवं रीत्या कर्तव्यः इत्यपेक्षा नास्ति इदं तु साध्यान्तरं भवति इति लघुचन्द्रिकाकारैः व्यवस्था कृता वर्तते। एवं रीत्या समीचीनम् अत्र रूपेण समागताः अस्माकम् आचार्याः मधुसूदनवर्याः तान् अहं सम्प्रार्थये स्वीयवचोभिः अस्मान् उद्बोधयन्तु इति। नमः सभायै शास्त्रिवर्यप्रमुखान् विदुषः प्रणमामि। शास्त्रिवर्येषु सत्सु न किञ्चिन्मया जल्पनीयम्। इदानीं विचारावसरे विवक्षितं सर्वम् उक्तमेव विद्वद्भिः। द्वित्रेषु विषयेषु सर्वैः विद्वद्भिः स्वस्वोपात्तविषये सम्यक् विचारः उपस्थापितः। व्युत्पत्तिवादे
घञन्तस्यापि शक्तिरुपयते इति मतं सम्यक् उपस्थापितमासीत्। क्रियाविशेषणानां कर्मत्वम् इत्यत्र क्रिया नाम धात्वर्थः, स्तोकः पाकः इत्यत्र कर्मत्वं नेष्यते, स्तोकं पचति इत्यत्र कर्मत्वम् इष्यते। इति स्थितिः। स्तोकं पचति इत्यत्र कर्मत्वोपपादनाय स्तोकपदार्थस्य क्रियापदम् अत्र सार्थकप्रत्ययान्त पदोपस्थाप्य प्रत्ययान्त धातुपस्थाप्य परम् इत्युक्तम्। घञः न कोऽप्यर्थः, अतः सः निरर्थकः प्रत्ययः भावघञ्, भावविहितः घञ् निरर्थकः, अतः सार्थकप्रत्ययान्त पदोपस्थाप्यत्वं तत्र नास्ति स्तोकः पाकः इत्यत्र। तस्मात् तत्र न कर्मत्वम् इति भट्टाचार्यैः उक्तं। तत्र तथापि तदुपरि विचारः वर्तते ग्रन्थान्तरे। स्तोकं जुगुप्सते इति प्रयोगः, एवं स्तोकं मीमांसते इत्यपि। तत्र सनः सन् प्रत्ययस्य अर्थविवक्षा नास्ति। मीमांसते इत्यनेन विचारयति इत्येव अर्थः विवक्षितः। एवं स्तोकं जुगुप्सते इत्यत्रापि सन् प्रत्ययार्थस्य विवक्षा नास्ति। एवञ्च तत्र कर्मत्व अनुपपत्तिः, यद्यपि तिङः अर्थवत्वम् अस्ति तत्र, परन्तु शबादिधातूनां सन् प्रत्यय व्यवधानात् तदन्तता सार्थकप्रत्ययान्तत्वम् उपपादयितुं न शक्यते इति अभिप्रायः इति एकः अंशः वर्तते। तदुपरितनकोटयः सन्त्येव, अयमेकः अंशः। पुनः अर्धपिप्पली इत्यादौ भट्टाचार्यैः पूर्वपदार्थप्रधाने अवीभावसमासे उत्तरपदस्य पिप्पली शब्दस्य पिप्पली समीपे लक्षणाम् अङ्गीकृत्य अर्धपदस्य तत्र उपकुम्भम् इत्यत्र कुम्भपदस्यैव कुम्भसमीपे लक्षणाम् अङ्गीकृत्य उपपदस्य तात्पर्यग्राहकत्वं स्वीकृतं। तदनुरोधेन आकाङ्क्षापि वर्णिता, परन्तु सम्भवति सार्थकत्वे तात्पर्यग्राहकत्वापरपर्याये निरर्थकत्वकल्पनम् अन्याय्यम् इत्यतः तत्र उपपदस्यैव उपकुम्भम् इत्यत्र कुम्भपदेन कुम्भसम्बन्धी लक्ष्यते, उपपदार्थश्च समीपः। तत्र कुम्भपदलक्ष्यार्थस्य अभेदान्वयः भवति, अतः कुम्भसम्बन्ध्यभिन्न समीपम् इति उपपदार्थविशेषक अन्वयबोधः वर्णितः दिनकरीये। तत्र च युक्तिः एवमेव रामरुद्रीये उक्ता। सम्भवति सार्थकत्वे निरर्थकत्व अङ्गीकारः अनुचितः इति। तत्रापि उपरि विचारः प्रवर्तते। एवं प्रकृतिविकृतिभाव तत्र चतुर्थी तदर्थार्थ बलहित रक्षित सुखरक्षितैः इति सूत्रार्थविचारः ब्रह्मजिज्ञासा इति समासार्थ विचारव्याजेन समासविचारव्याजेन सः विचारः प्रस्तुतः घनपाठिमहोदैः। तत्र अश्वायघासः इत्यत्र तादर्थ्यार्थे एव चतुर्थी तादर्थ्यसमासः अयम् इत्येव भट्टाचार्याणां निर्णयः अस्ति। तर्हि कथं समासः, प्रकृतिविकृतिभावाभावात् कथं समासः इति शङ्कित्वा
चतुर्थी अतएव शाब्दिकैः चतुर्थी इति योगविभागेन समासः उपपादितः इति तत्र समाधानम् उक्तं तदपि चिन्तनीयम् विचारान्तरम् अन्यत् इदानीं अद्वैतसिद्धिविचारे लघुचन्द्रिकाविचारे शास्त्रिपादा एव प्रमाणम् आदौ तु अन्यथाख्यातिविचारः आसीत् दीपिकानुसारेण प्रकाशिकानुसारेण सम्यक् उपपादितम् अतः सर्वेभ्यः विद्वद्भ्यः पुनः पुनः नमोवाकान् समर्पयामि। नमस्काराः। अतिथिवर्याणां धन्यवादाः अत्र समर्प्यते। एवं गुरुचरणानामपि अत्र धन्यवादाः, सर्वेषामपि विदुषामपि अत्र धन्यवादाः समर्प्यते। इदानीं वेदमन्त्रेण इयं सभा अत्र समाप्यते। कृष्णघनपाठिनां ॐ तत्संयोरयज्ञाय दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं तन्नो अस्तु द्विपदेः चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ सर्वेभ्यः नमस्काराः। नमस्कारः। नमस्कारः। नमस्कारः।